స్వామి స్టార్ట్ చేయండి. స్టార్ట్ చేయొచ్చు. ఒక్క నిమిషం. ఎస్. ओम गणानां त्वा गणपतिं ववामहे कविं कवीनामुपस्त्रवत्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानस्मृण्वन्नोतिविश्रितसादनं महागणाधिपतये नमः। प्रणो देवी सरस्वती वासे तिर्वासिनीपति धीनाममित्रेवतो श्री महासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरुवे सर्वलोकानां विशेषे पवनोगिणां निधये सर्वविद्यानां दक्षिणामूर्ते नमः। ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवं उपास्महे। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। श्रीगुरुभ्यो नमः। हरिः ओम्। ओम देवीं वाचमिदन्तदेवाः तां विश्वरूपां पशवो वदन्ति सानामन्त्रेष्वजुन्धानादिर्वागस्मानपुस्तुदेतु अयं मुहूर्तश्मुहूर्तोऽस्तु यशवो नाम रूपाभ्यां या देवी सर्वमङ्गलां तयो संस्पृणां पुंसां सर्वतो जयमङ्गलं लाभस्तेषां यहस्तेषां ततस्तेषां प्राभवां येषामिन्दे वृषामोर्दयस्तोजनात्तनाम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोस्तुते। महादेव्ये च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। लक्ष्मीनारायणाभ्यं नमः। उमामहेश्वराभ्यं नमः। वाणी हिरण्यगर्भाभ्यं नमः। विजयपुरन्दराभ्यं नमः। अरुन्धती वसिष्ठाभ्यं नमः। श्री सीतारामाभ्यं नमः। सर्वेभ्यो ब्राह्मणेभ्यो मनोजनेभ्यो नमः। अयं मुहूर्तश्मुहूर्तोऽस्तु या फलनीर्या अपरा अप्वायाश्च पुष्पिणी बृहस्पति प्रसूतास्तानं मुद्दण्डकं मसां फलं मनोरमणं पुत्रपौत्रप्रवचनं यस्मात् तस्मात् शिवमेश तदस्य अन्तःप्रयच्छ मे फलदानसम्पूर्णसकलफलाप्तिरस्तु। ओम बुद्धिर्यस्वजातवेदोपनिर्मितं नमः वसुभिश्च मह्यमावः जीवनं च दिशो दिशा। ओम बुद्धिर्यस्वजातवेदोपनिर्मितं नमः वसुभिश्च मह्यमावः जीवनं च दिशो दिशा। देवदेवताभ्यं नमः। ओम बुद्धिर्यस्वजातवेदोपनिर्मितं नमः वसुभिश्च मह्यमावः जीवनं च दिशो दिशा। देवदेवताभ्यं नमः। साक्षात् चंद्रगंधां धारयामि गन्धद्वारान्तराधनिशा नृत्यवस्त्रां पुरीश्वरीकिम् ईश्वरीकं सर्वभूतानां त्वामेव पयश्रियं गन्धां धारयामि गन्धस्य वर्णार्थं देवदेवताभ्यं नमः। हरिद्रकुङ्कुमं धारयामि हरिद्रकुङ्कुमानन्तरम् आयने देवपरायणे दुर्वारोहं तविष्णुने ददाश्च पुण्डरीके कानि समुद्रस्य गुहाय नानाविधपरिमलपत्रपुष्पां समर्पयामि देवदेवताभ्यं नमः। नानाविधपरिमलपत्रपुष्पां समर्पयामि। ओम आचम्याम। ओम केशवाय स्वाहा। ओम नारायणाय स्वाहा। ओम माधवाय स्वाहा। ओम गोविंदाय नमः। ओम विष्णवे नमः। ओम मधुसूदनाय नमः। ओम त्रिविक्रमाय नमः। ओम वामनाय नमः। ओम श्रीधराय नमः। ओम ऋषिकेशाय नमः। ओम पद्मनाभाय नमः। ओम दामोदराय नमः। ओम संकर्षणाय नमः। ओम वासुदेवाय नमः। ओम प्रद्युम्नाय नमः। ओम अनंताय नमः। ओम पुरुषोत्तमाय नमः। ओम अदोक्षाय नमः। ओम नारसिंहाय नमः। ओम अच्युताय नमः। ओम जनार्दनाय नमः। ओम गोविंद्राय नमः। ओम हरे नमः। ओम श्रीकृष्णाय नमः। ओम श्रीकृष्णपरब्रह्मणे नमो नमः। ओम तिष्ठन्तु भूतविशाचाः एते भूमिभारका एते शापविरोधिनां ब्रह्मकर्म समारभे महागणाधिपतिदेवतां गुरुदत्तात्रेय देवता सद्गुरु श्री साईनाथ देवता संप्रीत्य धर्मो भूत्।
ओम भवा ओम सवा ओम महां जनांदवा ओम सत्यं तत्सवितर्वरेण्यं भर्गो देवस्य देवी धियो यो न प्रचोदयात् ओमा पूज्योतरस अमृतं नमोद्भवस्वरम् मम उपाद समस्त दुर्दक्षेत्वर श्री परमेश्वर बुद्धिश्य पर ब्रह्म देवता स्वरूपम अखिलांड कोटि ब्रह्मांड नायकस्यादि मध्यांतरहितस्य सकल भुवन संरक्षणा विचक्षणा सृष्टि स्थिति लय तिरोधारानकारकस्य परब्रह्म देवता बुद्धिश्य परब्रह्म देवता प्रीत्यर्थम साक्षात् परब्रह्म देवता स्वरूपम गुरु दत्तात्रेय देवता स्वरूपम सद्गुरु श्री साईनाथ देवता चरण सन्निधौ शुभाभ्यां शुभे शोभने मुहूर्ते श्री महाविष्णाग्नेय प्रवर्तमानस्य आद्य ब्रह्मणाद्रि प्रार्थे स्मितवराह वैवस्वतमन्त्रे कलियुगे प्रथम पादे कौंचिद्वीपे रमणवर्षे ऐन्द्रकण्डे उत्तरमेकादशायां स्वस्ति श्री चान्द्रमानेन प्लवनाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ ज्येष्ठमासे शुक्लपक्षे चतुर्दश्याम् उपरि पौर्णिमायां शुभ नक्षत्र शुभकरणे एवं गुण विशेष विशिष्टायां शुक्लपक्ष संपूर्ण दिवसे एतत् दिवसे ज्येष्ठा नक्षत्रयुक्तानां शुभयोगे वरिजकरणे शुभ विष्टिकरणे शुभ नक्षत्र शुभकरणे एवं गुण विशेष विशिष्टायां यथाशक्ति सौम्यवासरिक्तायां सायंकाल समये सद्गुरु श्री साईनाथ देवता चरण सन्निधौ वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्धि द्वारा यजमानस्य साईनाथ गोत्रोद्भवस्य विस्कांसन शिरडी साई पालक मंडली सर्वसभ्यां सह कुटुंबस्य क्षेम स्थैर्य धैर्य विजय अभय आयु आरोग्य ऐश्वर्य त्रिजुक्तम सह कुटुंबस्य सवान्तकस्य एतत् पवनाम संवत्सरे सकल अपमृत्यु दोष परिहार सिद्धि द्वारा संपूर्ण आयुरारोग्य ऐश्वर्य सहित धन कनक वस्तु वाहन समृद्धिदं वरदान्य प्राप्त सिद्धं पुत्र पौत्राभिवृद्धिदं स्वगृहेन समस्त सन्मंगला प्राप्त्यर्थं आदित्यादि नवग्रहाणाम् अत्यंत अनुकूल अतिशय शुभफल अवाप्त्यर्थ सिद्धि द्वारा एतत् साई मंदिर दिनदिन प्रवर्धमानस्य वस्त्रार्थं सकल जनाकर्ष सिद्धं सकल जन यशो कीर्ति प्राप्त सिद्धि द्वारा एतत् साई मंदिर सकल भक्त जनानां धन कनक वस्तु रूपेण सहाय सहकार सिद्धि द्वारा साई मंदिर स्थानेन सकल दोष परिहार सिद्धिदं नित्यानदान प्राप्त सिद्धिदं शीघ्रमेव नूतन पाकशाला निर्माण योग्यता संकल्प सिद्धिदं सद्गुरु श्री साईनाथ देवता संप्रीचितं यजमानस्य श्रीमान श्रीगोत्रोद्भवस्य पडिसलिगोत्रोद्भवस्य हनुमंत नामधेयस्य आयुरारोग्यश्वर्या प्रचितं यजमानस्य धर्मपत्नी कलाधीनाम्नि दीर्घधरमांगल्य प्रशासितं यजमानस्य संस्कृतस्य रोहिणी नक्षत्रजातस्य विनय कुमार नामधेयस्य आयुरारोग्यश्वर्या प्रचितं धर्मपत्नी रेवती नक्षत्रजातस्य श्वेता नाम्नि दीर्घधरमांगल्य प्रशासितं यजमानस्य पौत्रिकस्य भाषा पुष्यमे नक्षत्रजातस्य हर्ष साई नाम्नि मखा नक्षत्रजातस्य महर्ष साई नाम्नि मंत्र विद्या प्राप्त सिद्धं आयुरारोग्यश्वर्या प्रचितं यजमानस्य कनिष्ठपुत्रः पडिसलिगोत्रोद्भवस्य आरुद्र नक्षत्रजातस्य विवेक कुमार नामधेयस्य धर्मपत्नी आरुद्र नक्षत्रजातस्य ज्ञानेश्वरी नाम्नि समुद्रस्य आश्लेष नक्षत्रजातस्य चिरंजीवी दैविक नामधेयस्य मंत्र विद्या प्राप्त सिद्धं यजमानस्य एलिसट्टगोत्रोद्भवस्य राजेंद्र नामधेयस्य यजमानस्य धर्मपत्नी श्रवणा नक्षत्रजातस्य विद्या नाम्नि समुद्रस्य चिरंजीवी लास्य नाम्नि मंत्र विद्या प्राप्त सिद्धं यजमानस्य पुण्यसलिगोत्रोद्भवस्य यजमानस्य सेने नामधेयस्य आयुरारोग्यश्वर्या प्रचितं धर्मपत्नी पद्मावती नाम्नि शीघ्रमेव सकल अपमृत्यु दोष परिहार सिद्धि द्वारा शरीर आरोग्यता प्रसिद्धि द्वारा समस्त मानसिक प्रत्यक्ष सिद्धि द्वारा दीर्घधर्मांगल्य प्रसाद सिद्धि द्वारा स्वगृहेन समस्त सन्मंगला प्राप्ति सिद्ध्यर्थम अन्योन्य दाम्पत्य सहाय सहकारेण आचंद्रात्म वंशावृत्ति गोत्रार्थ समस्त मानसिक प्रत्यक्ष वस्त्रार्थम यजमान संतुकस्य नवीन नामधेयस्य धर्मपत्नी मौनिका नाम्नि दीर्घधर्मांगल्य प्रसाद सिद्ध्यर्थम अन्योन्य दाम्पत्य सहाय सहकारेण पुत्र पौत्रार्थ द्वारा आचंद्रात्म वंशावृत्ति गोत्रार्थ स्वगृहेन समस्त सन्मंगला प्राप्त्यर्थं सद्गुरु श्री साईनाथ देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्धिदं यजमानस्य श्रीमान श्रीगोत्रोद्भवस्य श्रीमान श्रीगोत्रोद्भवस्य शिवगोत्रोद्भवस्य मकर नक्षत्रजातस्य अय्यप्पन मुत्तय नामधेयस्य आयुरारोग्यश्वर्या प्रचितं यजमानस्य धर्मपत्नी तिरुवोणम नक्षत्रजातस्य गीता मुत्तय नाम्नि दीर्घधर्मांगल्य प्रसाद सिद्धिदं शरीर आरोग्यता प्रसिद्धं समस्त मानसिक प्रत्यक्षवस्त्रार्थं यजमानस्य संस्कृतस्य सदयं नक्षत्रजातस्य मेयम्माय मुत्तय नामधेयस्य संपूर्ण आयुरारोग्यश्वर्या प्रचितं मृगशीर्ष नक्षत्रजातस्य सिगप्पी मुत्तय नामधेयस्य संपूर्ण आयुरारोग्यश्वर्या प्रचितं विद्या
प्राप्त सिद्धम हस्तं नक्षत्र यदश्याम रामस्वामी मुक्तेनाम देश्याम सह कुटुंबस्य क्षेम स्थैर्य धैर्य विजय अभयारोग्य ऐश्वर्याभिवृद्धिदं धन कनक वस्तु वाहन समृद्धिदं प्रधान्य प्राप्त सिद्धम सद्गुरु श्री साईनाथ देवता सहित वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्धि द्वारा स्वगृहेन समस्त सन्मंगला वाक्यर्थम यजमानस्य संतन महर्षि गोत्रोद्भवस्य यजमानस्य अविटम नक्षत्र यदस्य कुंभरास्यादियो नक्षनार्केन नामदेश आयुरारोग्यैश्वर्याभिवृद्धिदं धन कनक वस्तु वाहन समृद्धिदं संपूर्ण आयुरारोग्यैश्वर्याभिवृद्धि द्वारा धनधान्य प्राप्त सिद्धम यजमानस्य धर्मपत्नी मीना नक्षत्र यदस्य रेवती नक्षत्र यदस्य मीन रास्यादियो उमा रानी नामी दीर्घफलमांगल्य प्रसाद सिद्धम यजमानस्य समुद्रस्य ज्येष्ठा नक्षत्र यदस्य वृश्चिक रास्यादियो मुत्तुकुमार नामदेश यजमानस्य उद्योग स्थाने शस्त्रत्व सिद्धि द्वारा धन कनक वस्तु वाहन समृद्धिदं धनधान्य प्राप्त सिद्धम यजमानस्य धर्मपत्नी चित्रा नक्षत्र यदस्य तुला रास्यादियो शोभना नामी शरीर आरोग्यता प्रसिद्धं जातक स्थानेषु आदित्यादि नवग्रहाण अत्यंत अनुकूल अतिशय शुभ फल अवाप्यत्व सिद्धि द्वारा दीर्घ धर्मांगल्य प्रसाद सिद्धि द्वारा अन्योन्य दाम्पत्य सहाय सहकार सिद्धि द्वारा शीघ्रमेव नूतन स्वगृह निर्माण संकल्प सिद्धं सद्गुरु श्री साईनाथ देवता संपूर्ण अनुग्रह कृपा कटाक्षं श्रार्थं समुद्रस्य पुनर्वसु नक्षत्र यदस्य मिथुन रास्यादियो श्रेया नाम्नी उन्नत विद्या प्राप्त सिद्धं आयुरारोग्यैश्वर्याभिवृद्धिदं समुद्रस्य हस्ता नक्षत्र यदस्य कन्या रास्यादियो युक्ता नाम्नी उन्नत विद्या प्राप्त सिद्धं आयुरारोग्यैश्वर्याभिवृद्धिदं सह कुटुंबस्य क्षेम स्थैर्य विजय आयुरारोग्य ऐश्वर्याभिवृद्धिदं यजमानस्य श्रीमान श्री गोत्रोद्भवस्य नागल गोत्रोद्भवस्य रेवती नक्षत्र यदस्य सत्यानामदेश आयुरारोग्यैश्वर्याभिवृद्धिदं यजमानस्य धर्मपत्नी भरणी नक्षत्र यदस्य शशिकला नाम्नी दीर्घधर्मांगल्य प्रसाद सिद्धं अन्योन्य दाम्पत्य सहाय सहकारेण आचंद्रार्थं वंशावृद्धिगोत्राब्दयोस्राप्तं समस्त वार्षिककृत्यं श्राप्तं शरीर आरोग्यता प्रसिद्धं समुद्रस्य मखा नक्षत्र यदस्य साई श्रीनिवास नामदेश शीघ्रमेव उद्योग स्थिरत्व सिद्धि द्वारा उद्योग प्रवेश सिद्धि द्वारा धन कनक वस्तु वाहन समृद्धिदं धनधान्य प्राप्त सिद्धं यजमानस्य साईनाथ गोत्रोद्भवस्य धावस नामदेश यजमानस्य धर्मपत्नी भरणी नक्षत्र यदस्य लक्ष्मी प्रसन्ना नाम्नी अन्योन्य दाम्पत्य सहाय सहकारेण आचंद्रार्थं वंशावृद्धि गोत्राब्दयोस्राप्तं दीर्घधर्मांगल्य प्रसाद सिद्धं यजमानस्य सुगृहेन समस्त सन्मंगला वाप्यर्थं आदित्य नवग्रहाणां अत्यंत अनुकूल अतिशय शुभ फल अवाप्यर्थ सिद्धि द्वारा संकल्पित धर्माभीष्ट फल सिद्धि द्वारा साईनाथ देवता सहित वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्षं श्राप्तं यजमानस्य साईनाथ नागल गोत्रोद्भवति गोदावरी नाम्नी शरीर आरोग्यता प्रसिद्धं समस्त मानसिक कृत्यं श्राप्तं यजमानस्य मौरभार्गव गोत्रोद्भवस्य मौनभाग्य गोत्रोद्भवस्य पूर्वाभाद्रा नक्षत्र यदस्य विद्यारण्य नाम्नी शरीर आरोग्यता प्रसिद्धं संपूर्ण आयुरारोग्यैश्वर्याभिवृद्धिदं यजमानस्य धर्मपत्नी पुब्बा नक्षत्र यदस्य कल्पना नाम्नी दीर्घधर्मांगल्य प्रसाद सिद्धि द्वारा अन्योन्य दाम्पत्य सहाय सहकारेण आचंद्रार्थं वंशावृद्धि गोत्राब्दयोस्राप्तं समुद्रस्य धनिष्ठा नक्षत्र यदस्य दीप्ति नाम्नी उत्तराभाद्रा नक्षत्र यदस्य निधि नाम्नी अस्त्री नक्षत्र यदस्य नेहा नाम्नी श्रवणा नक्षत्र यदस्य सुप्रिया नाम्नी विद्या प्राप्त सिद्धं महासरस्वती करुणा कृपा कटाक्ष सिद्धं यजमानस्य मौनभार्गव गोत्रोद्भवति पूर्वाभाद्रा नक्षत्र यदस्य पद्मा नाम्नी शरीर आरोग्यता प्रसिद्धं संपूर्ण आयुरारोग्यैश्वर्याभिवृद्धिदं समस्त मानसिक कृत्यं श्राप्तं आत्रेय गोत्रोद्भवति ललिता दीक्षित नाम्नी शरीर आरोग्यता प्रसिद्धं समस्त मानसिक कृत्यं श्राप्तं सह कुटुंबस्य क्षेम स्थैर्य धैर्य विजयाभिवृद्धिदं ऐश्वर्याभिवृद्धिदं सद्गुरु श्री साईनाथ देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्धं यजमानस्य विशाख नक्षत्र यदस्य दक्षिणार्केन गोत्रोद्भव सत्रमहर्षि गोत्रोद्भवति विशाख नक्षत्र यदस्य दीपा नाम्नी शरीर आरोग्यता प्रसिद्धं समस्त मानसिक कृत्यं श्राप्तं गौतमस्य गोत्रोद्भवस्य आश्लेष नक्षत्र यदस्य माधुरी नाम्नी मूला नक्षत्र यदस्य अनुराग नामदेश आयुरारोग्यैश्वर्याभिवृद्धिदं यजमानस्य समुद्रस्य पूर्वाषाढ़ नक्षत्र यदस्य अद्वै नामदेश गौतमस्य गोत्रोद्भवस्य सह कुटुंबस्य क्षेम स्थैर्य धैर्य विजय आयुरारोग्यैश्वर्याभिवृद्धिदं सद्गुरु श्री साईनाथ देवता सहित वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्धि द्वारा एतत् प्लवनाम संवत्सरे सह कुटुंबस्य क्षेम स्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्याभिवृद्धि सहित वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्धि सहित आदित्य नवग्रहाणां अत्यंत अनुकूल अतिशय शुभ फल अवाप्यर्थ सिद्धि द्वारा संकल्पित धर्माभीष्ट फल सिद्धि द्वारा महालक्ष्मी करुणा कृपा कटाक्ष सिद्धि द्वारा धन कनक वस्तु वाहन समृद्धि सिद्धि द्वारा समस्त ऋणवाला निवृत्ति द्वारा सकल
सकल दृष्टि दोष परिहार सिद्धि द्वारा सकल रोगदोष निवारण सिद्धि द्वारा सकल आपात मृत्यु दोष परिहार सिद्धि द्वारा जातक स्थानेषु आदित्यादि नवग्रहाणां अत्यंत अनुकूल अतिशय शुभफल अवाप्य प्रसिद्धि द्वारा सद्गुरु श्री साईनाथ देवता वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थम यजमानस्य जन्म नक्षत्र जन्म राशि जन्म लग्न वशात् नाम नक्षत्र नाम राशि नाम लग्न वशात् द्वादशांश वशात् त्रिंशांश वशात् नवांश वशात् ये ग्रहाः अरिष्ट स्थानेषु स्थिताः तैस्तैः अत्यंत अनुकूल अतिशय शुभफल अवाप्य प्रसिद्ध्यर्थम वीर वेंकट सत्यनारायण स्वामी देवता व्रत सत्परिता संपूर्ण फलता सिद्धि द्वारा आदित्यादि नवग्रह देवता सहित अष्टदिक्पालक देवता सहित पंचलोकपालक देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्धिदम् एतत् दिवसे ज्येष्ठ मासे संपूर्ण दिवसे पौर्णिमायां सद्गुरु श्री साईनाथ देवता चरण सन्निधौ साईनाथ देवता संपूर्ण अनुग्रह कृपा कटाक्ष विश्राप्तम् यजमानस्य श्रीमान श्रीगोत्रोद्भवस्य शिवगोत्रोद्भवस्य यजमानस्य केटे नक्षत्रस्य नीला सत्यमूर्ति नामधेयस्य संपूर्ण आयुर आरोग्यश्वर्यावर्जनम् उद्योग स्थान शस्त्रत्व सिद्धि द्वारा धनकनक वस्तु वाहन समृद्धिदम् वरदान्य प्राप्त सिद्धिदम् समस्त मानसिक प्रत्यक्षं सार्थ विश्वास ब्रह्मपुत्री षण्मुख देवी नाम्नि रेवती नक्षत्रस्य षण्मुख देवी नाम्नि दीर्घधनवाङ्गल्य प्रसादितं समस्त मानसिक प्रत्यक्षं सार्थम् अन्योन्य दाम्पत्य सहाय सहकरण आचित्रार्थं वंशाप्ति गोत्राप्ति सार्थं समस्त मानसिक प्रत्यक्षं सार्थम् आदित्यादि नवग्रहाणाम् अत्यंत अनुकूल अतिशय शुभफलवरं शुक्रग्रह अत्यंत अनुकूल अतिशय शुभफलवरं सकल काम्याप्ति सिद्धं सर्वाभिष्ट प्रसिद्धं विश्वानस्य समुद्रस्य शिवगोत्रोद्भवस्य विक्रम का कृतिका नक्षत्रस्य विक्रांत नामधेयस्य आर्यन आर्यन नामधेयस्य जन्म नक्षत्रादि देवता प्रत्यक्ष देवता सहित अत्यंत अनुकूल विषय शुभफल अवाप्य प्रसिद्धं वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्धि द्वारा आर्यन नामधेयस्य विक्रांत नामधेयस्य मृत विद्या प्राप्त सिद्धिदं महासरस्वती करुणा कृपा कटाक्ष सिद्धिदम् एतत् दिवसे सद्गुरु श्री साईनाथ देवता चरण सन्निधौ साईनाथ देवता संप्रीचितं ज्येष्ठ मासे शुक्लपक्षे संपूर्ण दिवसे पौर्णिमायां सायंकाल समये सद्गुरु श्री साईनाथ देवता चरण सन्निधौ वीर वेंकट सत्यनारायण स्वामी देवता परिचितं विशेषं वीर वेंकट सत्यनारायण स्वामी व्रत पूजाख्यं कर्म करिष्ये तरंगत्वेन आदित्यादि नवग्रहाणाम् अष्टदिक्पालक देवता सहित पंचलोकपालक पूजाख्यं कर्म करिष्ये तरंगत्वेन सकल कार्य निर्विघ्नं समाप्त सिद्धिदं सकल विध मनोवांछा प्रसिद्धिदं महागणाधिपति पूजाख्यं कर्म करिष्ये तरंगत्वेन कलशाराधनाख्यं कर्म करिष्ये तरंगत्वेन कलशाराधनाख्यं कर्म करिष्ये कलशस्य मुखे विष्णुः कंठे रुद्र समास्ताः मूले तत्र स्थितो ब्रह्म मध्ये मातृणा स्मृतः कुक्षौ तु सागराः सर्वे सप्तति भावसुन्दरः ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणाम् अङ्गैः सहिताः सर्वे कलशाः समास्ताः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे कावेरी जलसन्निधौ आपो वैद्यं सर्वं विश्वा भूतान्यापा प्राणाभावपस्वरापन्नवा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 पस्वरा
देवा गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् कावेरी तुंगभद्रा कृष्णवेण्यात्मोदमे भागीरथी विद्यादा वज्रगा प्रकीर्तिता आज्ञां पूजा दुर्गचन्द्रिका सरस्वती देवमात्मनं च पूजा द्रव्याणि प्रोक्ष्य देवदासं प्रोक्ष्य आत्मानं च संप्रोक्ष्य महागणाधिपति देवताभ्यो नमः गणानां तदा गणपतिं भवामहे कविं कवीनां मपमस्रवस्तवं यस्त्राजं ब्रह्मणां ब्रह्मणस्पदा आनस्कुन्दन्नो देवस्यसादरं महागणाधिपति देवताभ्यो नमः ओम भूः गणपतिमावाहयामि ओम भुवः गणपतिमावाहयामि सुवः गणपतिमावाहयामि ओम भूर्भुवस्वाहा गणपतिमावाहयामि स्थापयामि पूजयामि अस्मिन् देवस्य प्राणनेनोऽहं देवोऽहं जोगपस्तेन या अमृतं वै प्राणाम् अमृतं प्राणानि विधास्तारं स्वामी सर्वं जगन्नाथाय तावत् कुर्वीतं हरिद्रबिम्बेस्मिन् रजितबिम्बेस्मिन् महागणपतिं सन्निधं कुरु
महागणाधिपतिवताभ्यो नमः शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानवत्मार्गं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तोपास्महे महागणाधिपतिवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि महागणाधिपतिवताभ्यो नमः अमृतमय प्राणामृत प्राणानि स्मरन्ते स्वामी सर्वं जगन्नाथाय तावत् वेदपेति भावेन विद्यसिद्धं गुरु महागणाधिपतिवताभ्यो नमः समर्पयामि महागणाधिपतिवता संप्रचित्तं पादयोः पाद्यं समर्पयामि महागणाधिपतिवताभ्यो नमः हस्तयोः समर्पयामि महागणाधिपतिवताभ्यो नमः मुखे शुद्धाशं समर्पयामि औपचारिकस्नानं ओम भद्रचरणे विद्याम देवा भद्रं पश्येमाक्षरतिजत्रां त्रिरण्ये सुवागं सुनोमि विश्वदेवी विदायु सुत्रेन्द्रं दशवा वस्तिना पुरुषाक्षवेदा सुत्रस्तारक्षश्मीरी वस्त्रा प्रस्वदत्रादु ओम शांति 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 महागणाधिपतिवताभ्यो नमः यथाशक्ति स्नानं समर्पयामि स्नानानन्तरं भव्यवस्त्राणि वस्त्रावस्त्रार्थम् अक्षतं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेन सजं पुरस्तात् आयुष्यमग्नं प्रतिसूरं यज्ञोपवीतवस्त्रयज्ञविदार्थं समर्पयामि गन्धद्वारान्त्रादर्शां नित्यवस्त्रां परिश्रीकिं विश्वरेकं सर्वभूतानां स्वाभिमोपवेश्यं गन्धान्धारयामि साक्षात् महागणपतिवता संप्रचितं गन्धस्य वर्गार्थं नानाविधपरिमलपुष्पां समर्पयामि पुष्पाणि पूजयामि ओम सुमुखाय नमः ओम एकदंताय नमः ओम कपिलाय नमः ओम गजगन्धकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम गणाधिपाय नमः ओम धूमकेतवे नमः ओम गणाधीक्षाय नमः ओम भालचंद्राय नमः ओम गजाननाय नमः ओम वक्रतुंडाय नमः ओम सूर्यगन्नाय नमः ओम हिरण्माय नमः ओम स्कंदपूर्वजाय नमः श्री महागणाधिपतिवताभ्यो नमः सर्वसिद्धिप्रदायकाय नमः महागणाधिपतिवता संप्रचित्तं षोडशनाम पूजां समर्पयामि धूपमाग्रापयामि महागणाधिपतिवताभ्यो नमः संपूर्ण अनुग्रह कृपागणाच्च सिद्धिं महागणाधिपतिदेवता प्रीत्यर्थं स्वामी अंदर ही धूपमाग्रापयामि वनस्पत्यै आख्ये सर्वदेवानां धूपोऽयं प्रतिष्ठितं महागणाधिपतिवताभ्यो नमः साक्षात् धूपं समर्पयामि धूपमाग्रावन्त्रं साज्यं त्रिवर्ति संयुक्तं अग्नायुस्तं प्रियं गृहाणमङ्गलं देवं त्रैलोक्यं दिग्रामः भक्त्यादि प्रप्रेक्षामि देवाय परमात्मने दीपंदरकापुरं दिव्य ज्योतिर्मोस्ते महाप्रसादात्मं दीपं दर्शयामि धूपदीपानन्तरं परिशुद्धां समर्पयामि नैवेद्यम् इति श्री महागणाधिपतिवतां संपूर्ण अनुग्रह कृपाकटाक्षसिद्धं सकलविधं मनोवाञ्छा फलसिद्धं महागणाधिपतिदेवता प्रीत्यर्थं ओम भगवत्स्वाहा तत्सर्वदेवेयं भगवो देवदेवी योगिरं प्रचोदयात् अतत्वाक्येन परिशिष्टामि अमृतमस्तोमदवस्वसि महागणाधिपतिदेवता संप्रचित्तं अग्निसफलान् निवेदना सहितं यथाशक्ति देवफलान् निवेदयामि ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्य मध्य पानि समर्पयामि प्रक्षालयामि पादौ प्रक्षालयामि मुखे शुद्धां समर्पयामि भोगी फलैश्चकर्पूरै नागवल्लीदले तमुक्ताचमायितं ताम्बूलं प्रदयेतां ताम्बूलार्थं महागणाधिपतिदेवता प्रचित्तं साक्षात् ताम्बूलार्थं अवसरार्थं भक्षितं साक्षात् ताम्बूलं समर्पयामि हिरण्यवाक्यं पूर्णं द्रावणोद्योतनेति एकदां ब्रह्मणो भारति एकदेव यजमान आयुर्तेजो ददाति वेदाः देवं पुरुषं महंसं आदित्यवर्णं भवत्वारे सर्वाणि रूपाणि चित्रतीरः महागणाधिपतिदेवताभ्यो नमः आज्यनीराजनं दर्शयामि नीराजनन्तरं परिशुद्धम् आचमनं समर्पयामि नमस्करोमि गणेश महाराज की जय सुभगस्य गदन्तश्चाकमिलो गजगन्नकः लंबोदरस्य विलोकराजगणाधिपः धूमकेतुर्गणाध्यक्षो फालचन्द्रो विदर्णां वक्रतुण्ड सर्वगन्धैरम्बस्कतर्वजा षोडशसहितानि नामानि यं परिशून्यादिपि विद्यारम्भे विदाये च प्रवेशकवेदिका संग्रामे सर्वकार्येषु विघ्नसहस्रजायिने एकदन्ताय विद्महे वक्रतुण्डाय देवी तन्नो दन्ति प्रचोदयात् महागणाधिपतिदेवताभ्यो नमः दिव्यस्वर्णमन्त्रपुष्पास्त्रार्थं
అర్చనాన్ని పుష్పాన్ని సమర్పయామి యాని కార్య భవాని కృతం ప్రదాన చ తాన తర్పణ సత్య ప్రదక్షిణ పదవినే పాపోహం పాపకర్మాణాం పాపస్వం త్రైమాం తుభ్య దేవాశుభ్రాకవత్రం అన్నిదాశనం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్షరక్షణాత్మం మహాగణాధిప దేవతాభ్యమ త్రయాత్మ నమస్కారాన్ సమర్పయామి చంద్రమాచ్ఛాదయామి చామరం బీజయామి దృశ్యందర్శయామి గీతం శ్రావ్యామి ఆందోళకానారయామి అస్వానారయామి గజానారయామి సకల రాజ్యోపచార భక్త్యోపచారం శక్త్యోపచార సర్వోపచారం సకలోపచారం సమస్త రాజోపచార పూజాం సమర్పయామి యస్మిచ్ఛాచనమోప్యాం తమ పూజా క్రియాదిషు యోనం సంపూర్ణతయాది సద్యోవందితవచనం మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిపం యత్పూజితం మయా దేవా పరిపూర్ణం నమస్తే అనియాధ్యాన ఆవాహనాది సాయంకాలం మహాగణాధిపతి దేవతా షోడశోపచార పూజాలు భగవాన్ సర్వాత్మక సర్వం శ్రీ మహాగణాధిపతి దేవతా పాదార్పణమస్తు మహాగణపతి దేవతా సంపూర్ణ అనుగ్రహం కృపాకటాక్ష సిద్ధిరస్తు వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కుర్వే దేవ సర్వకార్యేషు సర్వదా మహాగణాధిపతి దేవతా సంపూర్ణ అనుగ్రహ కృపాకటాక్ష సిద్ధిరస్తు సహస్రవర మహాదేవి శతమౌదాశనాంకుర సర్వగుం భర్గమే పాపం దుర్వాదుష్వప్ననాశిని మహాగణాధిపతి దేవతా సంపూర్ణ అనుగ్రహ కృపాకటాక్ష సిద్ధిరం మహాగణాధిపతి దేవతా పూజానుగ్రహ ప్రసాదం శిరసా గృహ్ణాతు ఓం నమో ఉపస్పృశ్యాం మహాగణాధిపతి దేవతా సంపూర్ణ అనుగ్రహ కృపాకటాక్ష సిద్ధిరం పూజానుగ్రహ ప్రసాదం స్వీకరించురు మహాగణాధిపతి దేవతా సంపూర్ణ అనుగ్రహ కృపాకటాక్ష సిద్ధిరం విధాసుని యజ్ఞేన యజ్ఞమేయంత దేవా తాన ధర్మాణి ప్రమాణ్యాసన్నం దేహనాత్మ మహిమానసన్నే యత్ర పూర్వే సాధ్యాసంత దేవా మహాగణాధిపతి దేవతాభ్యో నమః క్షేమాయ పునః ఆగమనాయ చ యథాస్థానముద్వాసయామి మహాగణాధిపతి దేవతా సంపూర్ణ అనుగ్రహ కృపాకటాక్ష సిద్ధిరస్తు సకల కార్యం నిర్విఘ్న పరిసమాప్త సిద్ధిరస్తు నిర్మాల్యం విసృజ్య ఓం నమోపస్పృశ్య మమ పూర్వోత్తర సంకల్పానుసారేణ సకల కార్య నిర్విఘ్న సమాప్త సిద్ధిం అన్యోన్య దాంపత్య సహాయ సహకారేణ ఆచంద్రార్థం వంశార్థ గోత్రార్థ్యవసరార్థం సమస్తవాన్ సముద్రతక్షమసరార్థం వీర వెంకట సత్యనారాయణ స్వామి వ్రతేన యథాశక్తి సాయంకాల సమయే పంచలోక పాలక పూజాఖ్యం కర్మ కరిష్యే ఓం గణానాం త్వా గణపతిం భవామహే కవిం కవీనామస్తవస్తవం జ్యేష్ఠరాజం బ్రహ్మణస్పదాత్ ఆపస్పుండన్నోతిభిస్సేదసాదనం మహాగణాధిపతి దేవతాభ్యో నమః సాంగం సాయుధం సవాహనం సవగ్నిం సముద్రీం సముద్రా సపరివార సమేతం గణపతిం లోకపాలకమావాహయామి స్థాపయామి పూజయామి ఓం గౌరీ విమాయ సలిడాని తచ్చత్వేకపదే ద్విపదేశా చతుష్పదే అష్టాపదే నవపదే భవోషే సహస్రాక్షర పరమే వ్యోమన్నం సాంగం సాయుధం సవాహనం పత్నీం పుత్ర పరివార సమేతం గౌరీం లోకపాలకమావాహయామి స్థాపయామి పూజయామి ఇదం విష్ణుర్విచక్రమే త్రైధాదిం దేవతం సమూఢవస్య పాకం సురే సాంగం సాయుధం సవాహనం సత్యం సముద్రీం సముద్రా సపరివార సమేతం విష్ణుం లోకపాలకమావాహయామి స్థాపయామి పూజయామి బ్రహ్మజ్ఞానం ప్రథమం ప్రస్తాద్య సేవచ సురుచో వేనహావాం సముజ్ఞాత్మా అస్యరిష్టాం సతస్యోనిమస్తస్య వహం సాంగం సాయుధం సవాహనం సత్యం సముద్రీం సముద్రా సపరివార సమేతం బ్రహ్మాణం లోకపాలకమావాహయామి స్థాపయామి పూజయామి తద్రుద్రాయ ప్రచేతసే మేడుస్తవాయ సవ్యసే ఓచేమ శక్తమృదేం సాంగం సాయుధం సవాహనం సత్యం సముద్రీం సముద్రా సపరివార సమేతం లోకం రుద్రం లోకపాలకమావాహయామి స్థాపయామి పూజయామి పంచలోక పాలక దేవతాలు సంపూర్ణ అనుగ్రహ కృపాకటాక్ష సిద్ధిం సకలారాధనై స్వక్షితం ఆదిత్యాది నవగ్రహ దేవతా సంపూర్ణ అనుగ్రహ కృపాకటాక్ష అవసరార్థం ఆదిత్యాది నవగ్రహ దేవతా ప్రీత్యర్థం ఓం సూర్యారిష్టేత సంప్రాప్తే సూర్య పూజాంచకారేతు సూర్య ధ్యానం ప్రవక్ష్యామి ఆత్మపీడోపశాంతయే ఓం వేదే మధ్యే లలిత కమలే కర్ణికాయాం రదత్త సత్తాస్వర్గో రణరచివపు సప్తరచ వివాహో గోత్రే రమ్యే బహుళే కాస్య వాక్య పురుషా కాళింతాఖ్య విషయంత ప్రాముఖ పద్మాస్తా పద్మాసనో పద్మకరో వివాహో పద్మజ్యోతి సప్తదురంగ వాహనం దివాకరో లోకవపు కిరీటి
मयि प्रसादं विदधाते वहं आकृष्णेन रजसावक्तमानं निवेश्यम् अमृतं वर्तन्त्यां हिरण्येन सवितारहेण देवो याति भुवनापि पश्यन्नु अग्निं दूतं वरुणीमहे होतारं विश्ववेदम् अस्य यज्ञस्य सुकृतं कद्रुत्कायं विकेशे मीढस्तमय तपेशे ओचेम शतमकुमृते अधिदेवता प्रत्यदेवता सहितं सूर्यग्रह प्रसादिते सूर्यग्रहाराधने विनियोगा ओम भवस्वः सूर्यग्रहास्य सूर्यग्रहं रक्तवर्णं रक्तगन्धं रक्तरश्मि रक्तवाल्यां प्रदरं रक्तचक्रध्वजरदवदाय सविदं दिव्यरसमार्गं मेरुं प्रदक्षिणे कुर्वाणं क्रीडिनं सुखासीनं पत्नी पुत्र परिवार समेतं ग्रहमण्डले प्रस्फुरणे सूर्यग्रहस्य मध्यवर्तुलाकारमण्डले स्थापितवन्तं सूर्यग्रहमावाहयामि स्थापयामि पूजयामि चंद्रारिष्टे संप्राप्ते चंद्र पूजां च कारये चंद्र ध्यानं प्रवक्ष्यामि मनप्रीडोपशान्तये ओम आप्यायस्य समेत देवी सुतः सोमवष्ट्यं भवावाजस्य संगदे अप्सु मे सोमो अब्रवीत् अंतर्विश्वान् भेषजम् अग्निं च विश्वशंभुव बापस्य विश्ववेष्टिः गौरी मे माय सलिलारक्षत्वेकपदे विपदि च चतुष्पदे अष्टापदे नवपदे भवुषि सहस्राक्षरे प्रमेभ्योम् अधिदेवता प्रत्यदेवता सहितं चंद्रग्रह प्रसादिते चंद्रग्रहानादरे विनियोगाम् ओम भवस्वः चंद्रग्रहास्य चंद्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतवाद्यां प्रदरं श्वेतच्छत्रध्वजरदवदाय सुविदं दिव्यरसमार्गं मेरुं प्रदक्षिणे कुर्वाणं क्रीडिनं सुखासीनं पत्नी पुत्र परिवार समेतं ग्रहमण्डले प्रस्फुरणे आग्नेय सूर्यग्रहस्य आग्नेय दिक्पागे समचतुस्राकारमण्डले स्थापितवन्तं चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि पूजारिष्टे संप्राप्ते कुजपूजां च कारये कुजध्यानं प्रवक्ष्यामि रोगपीडोपशान्तये ओम अग्निर्गोर्धाद्यवक्रकत्पदे प्रदेव्यायम् अपागुवेदागं सजन्मदे शोनाप्रदे भवानुच्चरानिवेशने यच्छान सर्वसम्प्रदाः क्षेत्रस्य वदिनावयवम् इदेरेव यामसि गावश्वं पोषयित्नवास्नो मृडादि कुशेके अधिदेवता प्रत्यदेवता सहितं कुजग्रह प्रसादिते कुजग्रहाराधने विनियोगः ओम भवस्वाहा कुजग्रहास्य कुजग्रहं रक्तवर्णं रक्तगन्धं रक्तपुष्पं रक्तमाल्यां प्रदरं रक्तच्छत्रध्वजरदवदागः सुविदं दिव्यरसमारुणं मेरुं प्रदक्षिणे कुर्वाणं क्रीडिनं सुखासीनं पत्नी पुत्र परिवार समेतं ग्रहमण्डले प्रस्फुरणे सूर्यग्रहस्य दक्षिणदिग्भागे त्रिकोणाकारमण्डले स्थापितवन्तं कुजग्रहमावाहयामि स्थापयामि पूजयामि बुधारिष्टे संप्राप्ते बुधपूजां च कारये बुधध्यानं प्रवक्ष्यामि बुद्धिपीडोपशान्तये ओम बुद्धिस्वाग्ने प्रजागस्ते निस्तापूर्ते सकंचरे धामयच्च परत्रण्वक्स्वामित्रैवर्मन्वादाकुं सीत्वैदन्तवेदम् इदं विष्णुविचक्रमे नेत्राग्रे धारिते पदं समूढवस्य पादं सुरे सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वं परमाणितं विश्वं नारायणं परं विश्वमेवेदं पुरुषस्वपजीवने महामृतिपदां चित्तमः अधिदेवता प्रत्यदेवता सहितं बुधग्रह प्रसादिते देवग्रहावदने विनियोगम् ओम भवस्वाहा बुधग्रहास्य बुधग्रहं पेदवदनं पेदगन्धं पेशपुष्पं पेदवाद्यां प्रदरं पेतच्छत्रध्वजरदवदागः दिव्यरसमारुणं मेरुं प्रदक्षिणे कुर्वाणं क्रीडिनं सुखासीनं पत्नी पुत्र परिवार समेतं ग्रहमण्डले प्रस्फुरणे सूर्यग्रहस्य ईशान्यदिक्भागे बाणाकारमण्डले स्थापितवन्तं बुधग्रहमावाहयामि स्थापयामि पूजयामि गुरुवारिष्टे संप्राप्ते गुरुपूजां च कारये गुरुध्यानं प्रवक्ष्यामि सन्तानपीडोपशान्तये ओम बृहस्पति अभिर्यो अरह आद्यवद्विवाशकृतवज्जनेषु यद्येत यच्चवसत्तातस्मात् निर्वणं देहितं ब्रह्मविज्ञानं प्रथमं पुरस्तात् विसेविच सुरचो वेनावा समुज्ञावमा अस्य विस्तासस्य नमस्य शिवः इन्द्रं वो विस्पतस्रवान् एकनेभ्यः अस्माकमस्तु केवलः शान्तं सायुधं आदिदेवता प्रत्यदेवता सहितं बृहस्पति ग्रहं ससति देवग्रहात्रेण्योगा ओम भवस्वः बुधग्रहयानिच बृहस्पति ग्रहं कर्कवर्णं कर्कन्दं कर्कवश्मं कर्कमाल्यां प्रदरं कर्कच्छत्रध्वजरदवाय सुविदं दिव्यरसमारुणं मेरुं प्रदक्षिणे कुर्वाणं क्रीडिनं सुखासीनं पत्नी पुत्र परिवार समेतं ग्रहमण्डले प्रस्फुरणे सूर्यग्रहस्य उत्तरदिक्भागे दीर्घचतुरस्राकारमण्डले स्थापितवन्तं बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि शुक्रारिष्टे संप्राप्ते शुक्रपूजां च कारये शुक्रध्यानं प्रवक्ष्यामि भाग्यपीडोपं तत्रपीडोपशान्तये शुक्रन्तेन नित्यन्तेन त्रिशुरुपयः नित्यादिवासि विश्वाहि मायावसस्पदावत्रादे पुष्पेराजरस्तु इंद्राणी मासुनारिषु सपत्नी महावस्त्रवं नह्यस्य अपरज्जरसावर्तेवदि इंद्रमत्पयेवाय स्वं यदासार्यते समस्तस्य तव प्रणीत नमस्वर सर्वन्नागलासंतकमस्यज्ञा अधिदेवता प्रत्यदेवता सहितं शुक्रग्रह प्रसादिते शुक्रग्रहाराधने विनियोगः ओम भवस्वां शुक्रग्रहस्य शुक्रग्रहं शुक्रग्रहं श्वेतवर्णं श्वेतगन्धं श्वेतपुष्पं श्वेतवाद्यां प्रदरं श्वेतच्छत्रध्वजरदवदागः
दिव्य स्मारणं मेरुं प्रदक्षिणे कृपाणं किरीटिनं सुखासीनं पत्नी पुत्र परिवार समेतं ग्राममण्डले स्थिरणे सूर्यग्रास्यां प्राग्दिग्भागे पञ्चकोणाकारमण्डले स्थापितवन्तं शुक्रग्रामवाह्यानि स्थापयामि पूजयामि सन्य अरिष्टेत संप्राप्ते सन्य पूजांचकारे सन्य ध्यान प्रवक्ष्यामि प्राणपीडोपशान्तये शमग्निरग्निविस्कर चन्द्रसव सूर्यः शम्बातो वात्प्रभावसितः यमाय स्वमकुं सुरताय यमाय स्वमकुं सुरताय जुहदा यमाय हविः यमकुं यज्ञो गच्छति ज्ञोदोर्कृतः प्रजापतेन तद्देतान्यो विश्वाजातानि प्रता भगवान् यत्कावास्ते देवस्तन्नो अस्तु वैगस्यां प्योरहीडाम् अधिदेवता देवता सीदं शरीरग्रह प्रशासितं शरीरग्रह आराधने नियोगम् ओम भूस्वाहा शरीरग्रहस्यां शरीरग्रह महादेशं नीलवर्णं नीलगन्धं नीलपुष्पं नीलमाल्यां वर्धनं नीलछत्रध्वजरवदाय स्विदं दिव्यस्मारणं वेरं प्रदक्षिणे कृपाणं किरीटिनं सुखासीनं पत्नी पुत्र परिवार समेतं ग्रहमण्डले प्रसिद्धकरणे सूर्यग्रहस्य पश्चिमदिग्भागे धनुराकारमण्डले स्थापितवन्तं शनेश्वरग्रहं मावाहयामि स्थापयामि पूजयामि राहु अरिष्टेत संप्राप्ते राहु पूजां चकारयेत् राहु ध्यानं प्रवक्ष्यामि चक्षुपीडोपशान्तये कयालस्यत्रया अभूदुदिस्तापस्तनाः कयासनिष्ठियागदाः आयङ्गोः स्थिरकर्मे तस्मन्मातं पुनः पितरं च प्रेप्सुवः नमो अस्मसर्पेभ्यो ये के च पृथिवे मनु ये अन्तरिक्षे दिव्येभ्यः सर्पेभ्यो नमः अधिदेवता प्रत्यदेवता सहितं राहुगणा प्रशासिते राहुगणाराधनेयोगः ओम भूर्भुवस्वः राहुगणयानिश्चं राहुगणं धूम्रवर्णं धूम्रगन्धं धूम्रपुष्पं धूम्रवाल्यां प्रधनं धूम्रछत्रध्वजरवदाकाशविदं दिव्यरस्मारणं मेरुम् अप्रदक्षिणे कुर्वाणं किरीटिनं सुखासीनं पत्नी पुत्र परिवार समेतं ग्राममण्डले प्रसिद्धकरणे सूर्यग्रहस्य निरुद्धदिग्भागे शुल्पाकारमण्डले स्थापितवन्तं राहुगणमावाहयामि स्थापयामि पूजयामि केतु अरिष्टेत संप्राप्ते केतु पूजां चकारयेत् केतु ध्यानं प्रवक्ष्यामि ज्ञानपीडोपशान्तये केतुं कृण्वन्न केतवे पेशो मर्या अपेशे शवशद्दरजायिदां सचित्रचित्रं चदन् तमस्मै चित्रक्षत्रचित्रसंवयोधां चन्द्रं त्रयं प्रविरुणं चित्रचन्द्रार्जुनदेवस्वां ब्रह्मादेवानां पदवे कवीनां ऋषित्राणां वैशोभृतानां चोरपुत्राणां कर्मणां सोदवत्येतिरेवन्नं अदेवता प्रत्यदेवता सिदं केतुगणा प्रशासिते केतुगणाराधने विनियोगां ओम भूस्वाहा केतुगणयागस्यां केतुगणं चित्रवर्णं चित्रगन्धं चित्रपुष्पं चित्रमाल्यां प्रधरं चित्रचत्रध्वजरवदाकाशविदं दिव्यस्मारणं मेरुम् अप्रदक्षिणे कुर्वाणं किरीटिनं सुखासीनं पत्नी पुत्र परिवार समेतं ग्राममण्डले प्रसिद्धकरणे सूर्यग्रहस्य वायुदिग्भागे ध्वजाकारमण्डले स्थापितवन्तं केतुगणमावाहयामि स्थापयामि पूजयामि आदित्यनवग्रहदेवतां सकलाराधनै स्वच्छितम् ओम इंद्रं गो विस्पतस्परे हवामहे जनेभ्याम् अस्माकमस्तु केवलः साङ्गं सायुधं सवाहनं सदग्निं समुद्रीं समुद्रा सपरिवार समेतं प्राक्दिग्बालकम् इंद्रमावाहयामि स्थापयामि पूजयामि अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सकृतं साङ्गं सायुधं सवाहनं सदग्निं समुद्रीं समुद्रा सपरिवार समेतं आग्नेयदिग्बालकम् अग्निमावाहयामि स्थापयामि पूजयामि यमाय सोमकुं सुरुता यमाय दुतावि यमकुं यज्ञो गच्छतिग्नियोतो अरुणुदा साङ्गं सायुधं सवाहनं सदग्निं समुद्रीं समुद्रा सपरिवार समेतं दक्षिणदिक्पालकं यममावाहयामि स्थापयामि पूजयामि मोषणं परापरानुते दृढादेशं पदिस्तु कृष्णयासा साङ्गं सायुधं सवाहनं सदग्निं समुद्रीं समुद्रा सपरिवार समेतं निरुद्धदिक्पालकं निरुद्धमावाहयामि नैरुद्धदिक्पालकं निरुद्धमावाहयामि स्थापयामि पूजयामि इमं मे वरुणस्रुते हवां मध्याच प्रणियां त्वामवस्विराजके तत्पायामि ब्रह्मणवन्दमानसदाशा अन्ते यजमानो अभिप्रिये साङ्गं सायुधं सवाहनं सदग्निं समुद्रीं समुद्रा सपरिवार समेतं पश्चिमदिक्पालकं वरुणमावाहयामि स्थापयामि पूजयामि तव वायु बृहस्पते तुष्टुजामातरद्भुताम् आवांशा प्रणीमहे साङ्गं सायुधं सवाहनं सदग्निं समुद्रीं समुद्रा सपरिवार समेतं वायुदिक्पालकं वायुमावाहयामि स्थापयामि पूजयामि सोमो धीरगं सोमो अर्पन्तवासकं सोमो वीर्यं कर्मण्यं ददाति साधन्यं कृतिकं सवेयं तस्मै साङ्गं सायुधं सवाहनं सदग्निं समुद्रीं समुद्रा सपरिवार समेतं उत्तरदिक्पालकं कुबेरमावाहयामि स्थापयामि पूजयामि तमीशानं जगतस्तुषत्प्रेम धियं जन्ममनसे होमये वयं पूषानो यदावेदां वसुत्रते रक्षसां वायुतस्वये साङ्गं सायुधं सवाहनं सदग्निं समुद्रीं समुद्रा सपरिवार समेतं ईशानदिक्पालकं ईशानमावाहयामि स्थापयामि पूजयामि
पंचलोक पालक देवता सहित अधिदेवता प्रत्यक्ष देवता सहित आदित्य नवग्रह देवता सहित अष्टदिक्पालक देवता प्रीत्यर्थम यथाशक्ति षोडशोपचार पूजा कर्म करिष्ये। आदित्य नवग्रह देवता नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः आद्यं समर्पयामि मुखे शुद्धम् आचमनं समर्पयामि औपचारिक स्नानं ओम नमो हिंसामि भवः कारणं आदित्यादि नवग्रह देवता सहित अष्टदिक्पालक देवता सहित अष्टदिक्पालक देवता प्रीत्यर्थं ददामि चंद्रगंधां धारयामि पुष्पाणि पूजयामि। ओम गणपते नमः ओम गौरीये नमः ओम विष्णवे नमः ओम ब्रह्मणे नमः ओम रुद्राय नमः। ओम विष्णवे नमः रुद्राय नमः पंचलोकपालक देवताभ्यो नमः ओम सूर्यग्रहाय नमः ओम चंद्रग्रहाय नमः ओम कुजग्रहाय नमः ओम बुधग्रहाय नमः ओम बृहस्पतिग्रहाय नमः ओम शुक्रग्रहाय नमः ओम शनिश्चराय नमः ओम राहवे नमः ओम केतवे नमः ओम इंद्राय नमः ओम अग्नये नमः ओम यमाय नमः ओम निरृतये नमः ओम वरुणाय नमः ओम वायवे नमः ओम कुबेराय नमः ओम ईशानाय नमः। पंचलोकपालक देवता सहित आदित्य नवग्रह देवता सहित अष्टदिक्पालक देवता संपूर्ण अनुग्रह कृपाकटाक्ष सहस्रार्धं नानाविध परिमल पुष्पं समर्पयामि। आद्रे सर्वदेवानां धूपोऽयं प्रतिगीतं धूपमाग्रापयामि धूपमाग्रानन्तरं साक्षात् दीपं दर्शयामि धूपदीपानन्तरं परिशुद्धाचं समर्पयामि। पंचलोकपालक देवता सहित अष्टदिक्पालक देवता सहित आदित्यादि नवग्रह देवता संपूर्ण अनुग्रह कृपाकटाक्ष सहस्रार्धं नानाविध फलनैवेद्यानि ओम भूर्भुवस्सुवः योऽयं प्रत्या अदन्वाक्येन परिशिष्यामि अमृतमस्तु अमृतमस्मसि। आदित्यादि नवग्रह देवता सहित पंचलोकपालक देवता सहित अष्टदिक्पालक देवता प्रीत्यर्थं षोडशोपचार पूजा सहस्रार्धं विधासन्ति काश्मीर फलानि निवेदन सहित कदली फलानि निवेदन सहित तत्फलानि निवेदयामि। ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्य मध्य पादं समर्पयामि प्रक्षालयामि पादं प्रक्षालयामि मुखे शुद्धां समर्पयामि उत्तराभूषणं समर्पयामि। भोगी बलस्य कर्पूरे नागवल्लीदले तमुक्ताचकसमायुक्तं ताम्बूलं प्रदुहेतं ताम्बूलार्थं पुष्पाणि समर्पयामि। अक्षतानि साक्षात् अक्षतानि समर्पयामि साक्षात् ताम्बूलं समर्पयामि। हिरण्यपात्रं दधामि मदप्योतरेति रात्रमनोपारति एकदेव यजमानम् आयुस्तेजो ददाति। पंचलोकपालक देवता सहित अष्टदिक्पालक देवता सहित आदित्य नवग्रह देवता संपूर्ण अनुग्रह कृपाकटाक्ष सहस्रार्धं विधासन्ति आज्यनिराजनं दर्शयामि नमस्करोमि। साईनाथ महाराज की जय। वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपाकटाक्ष सहस्रार्धं विधासन्ति आदित्य नवग्रह देवता सहित पंचलोकपालक देवता सहित अष्टदिक्पालक देवता संपूर्ण अनुग्रह कृपाकटाक्ष सहस्रार्धं षोडशोपचार पूजा तत्फलं सकल देवता आधार्पणमस्तु सकलाराधनै स्वर्चितम्। पंचलोकपालक देवता सहित अष्टदिक्पालक देवता पूजानुग्रह प्रसादं स्वीकरं कुरु। आदित्य नवग्रह देवता संपूर्ण अनुग्रह कृपाकटाक्ष सहस्रार्धं पूजानुग्रह प्रसादं स्वीकरं कुरु। ओम नमोपस्पृश्य मम उवाच संस्कृत क्षेत्र द्वारा श्री परमेश्वर उद्देश्य परब्रह्म देवता स्वरूप साक्षात् साईनाथ देवता चरणसन्निधौ एतत् ज्येष्ठ मासे शुक्लपक्षे संपूर्ण दिवसे पौर्णिमायां
शुभ नक्षत्र शुभ करणे एवं गण विशेष विशिष्टायां एतद् दिवसे सायंकाल समये सद्गुरु श्री साईनाथ देवता चरण सन्निधौ वीर वेंकट सत्यनारायण स्वामी देवता प्रतेरा यथाशक्ति महागणाधिपति देवता सहित पंचलोक पालक देवता सहित आदित्याग्रह देवता सहित अष्टदिक्पालक देवता पूजा अनंतरम साक्षात् वीर वेंकट सत्यनारायण स्वामी देवता प्राण प्रतिष्ठाप्याख्यं कर्मणि सकल विघ्न सर्वदोष परिहरणं यथाशक्ति प्रतिमा शोधनम करिष्ये। प्रतिमा शोधनेन यथाशक्ति पंचामृत मंगलाभिषेकाख्यं कर्म करिष्ये। అనుకోకుండా సైడ్ కాదు నేను ఎక్కడ పెట్టాలని ఆలోచిస్తాను. ప్లేట్ ओम वीर वेंकट सत्यनारायण स्वामी देवता प्रीत्यर्थम ओम आप्याय समेत देवी सुतस्वमृत्यं भवावाजस संगरे ओम आप्याय समेत देवी सुतस्वमृत्यं भवावाजस संगरे ओम दरिद्रावर्ण आकाशं विष्णुरस्य वाजिना सुरभिनाम कात्तरस्त्रणायुतं शितार्षतुं भद्राश्रमयामि दरिद्रावर्ण आकाशं विष्णुरस्य वाजिना सुरभिनाम कात्तरस्त्रणायुतं शितार्षतुं रत्नास्त्रपयामि रत्नास्त्रपयान्तरम् ओम शुक्रवसज्योतिर्षितेजोषि देवो वस्विदोत्तनां स्वचित्रेण पुत्रेण वसो सूर्यस्य रश्मिभिः ओम शुक्रवसज्योतिर्षितेजोषि देवो वस्विदोत्तनां स्वचित्रेण पुत्रेण वसो सूर्यस्य रश्मिभिः धावते वीरवेंकटसत्यनारायणदेवताभ्यो नमः आज्ञेन समयामि मधुवाकारुकायणे मधुच्चन्ति सिद्धवाः माते तस्वत्तोषधे मधुरं तपदोषधे मधुवाक्यं मृजां मधुच्योदस्तं पिताववान्नमस्ते मधुवाक्यमस्तुप्रिया माते ताववसुनः वीरवेंकटसत्यनारायणदेवताभ्यो नमः मधुना समयामि मधुसमयानन्तरं स्वारुपवस्य दिव्याय जन्मने स्वादनिद्राय समवेदुनाम्ने स्वादनिद्राय वर्णाय वायवे द्वास्पदेववाक्यं प्राप्यः वीर वेंकट सत्यनारायण स्वामी देवताभ्यो नमः यथाशक्ति शर्करा स्नापयामि वीर वेंकट सत्यनारायण स्वामी देवता प्रीत्यर्थं शुद्धोदक स्नानम् ओम मापोहिस्तामय भवान् स्थानमुच्येतदातनां महेरणाय नक्षते योमस्वतमोरसः तस्य भागितेनः पुष्टिरेव मातरः तत्परङ्गमावो सच्याय निर्मलम् आपो जनकाजनः शुद्धोदक स्नानं समर्पयामि वीर वेंकट सत्यनारायण स्वामी देवता प्रीत्यर्थं शुद्धोदक स्नापयानन्तरं पंचामृत मंगलाभिषेकं शुद्धोदकं परिशुद्धाजं समर्पयामि हिरण्यवासं पूर्णं सदारसं योसरेकनां ब्रह्मणोपासि एकदेव निशमानं आयुस्तेजो ददाति वीर वेंकट सत्यनारायण स्वामी देवताभ्यो नमः यथाशक्ति आज्य नीराजनं दर्शयामि पंचामृत मंगलाभिषेकानन्तरं आज्य नीराजनं दर्शयामि नमस्करोमि सत्यनारायण स्वामी की जय। वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थं पंचामृत मंगलाभिषेकानन्तरं शुद्धोदक स्नापयं च करिष्ये। शुद्धोदक स्नापयं च करिष्ये। ओम तच्छन्यो रावणीमहे गातुं मेज्ञाय गातुं मेज्ञपदे देवे स्वस्तिरस्ता स्वस्तिरवान् विद्याः पुंजिकातवेशं तन्नां पुरुषे शक्तिदुष्पदे ओम शान्ति शान्ति शान्ति
सत्यनारायण स्वामी देवता चित्तम संक्षिप्त पुरुषोक्त विधानेन विधाति विशेष मंगलोदक समयाम समर्पयामि हिरण्यवर्णां परिणीं समुद्रसमुद्रयां चत्रां हिरण्मयीं लक्ष्मीं लोकभावां तां महावाह जातवेदोरक्षीमरुगामनीं अस्यां हिरण्यं विद्येयं कामश्वपुरुषाणाम् अशोरवामनमभ्यां कृष्णावप्रोदिं श्रीं देवी मुक्ते श्रीमादेवी सुदां तत्सोमस्मिदां हिरण्यं प्राकारां आत्तासन्ति सुप्तां प्रियं देवी अग्ने सुदां वर्णां स्वामी मुक्ते श्रियं चत्रां भासं साज्वन्ति प्रियं लोके देवतावलारां तापत्रिं शरणं प्रवद्ये लक्ष्मीं सुदां स्वामिदेव आदित्यवर्णे समसोदि जातवरस्तं सत्यबलां मुक्तवायान्तरायाश्च वाक्या लक्ष्मी उभय तमाम देव सत्यमणिनादां प्रादस्तोस्त्रां सिद्धरारं सिद्धवासा प्राञ्जलिता भगवेन्नास्यम्यं अमोदं मस्मज्जातत्वादिं विजयकुरां इंद्रद्वाराद्रादृश्यादिन्दुस्तां श्रीकिं ईश्वरेकं सर्वभूतानां स्वामिहोपैश्रियं श्रीके मे भजगं अलक्ष्मीके मे नचदं परसत्ता ममासूतिं वाच सत्यमजेमहि पशूनां पुण्यस्वैश्रेष्ठेतावतां कर्तमेन प्रजाभूताभिः सम्भवदत्तमां श्रियं वामे वेगरे मात्रं तत्पमानि आपस्वजन्तुर्धारिष्ठेकविश्वेश्वे निचदेवी मातरं श्रियं वामे वेगरे आर्द्रां चक्करणीकस्मिन् सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं यातमे लोकमावां आर्द्रां पुष्करणीं पुष्पिन्दडां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं यातमे लोकमावां तां महावाह यातमे लोकमीं अस्यां हिरण्यं प्रबोधुर्गावो राष्ट्रपुष्पानं विन्देयं पुरुषाणं महादेवे च विद्महे विष्णुपत्ने च धीमहि तन्नो लक्ष्मीं प्रचोदयात् महादेवता स्वरूप साक्षात् वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्षमसरार्थ विदास्मि शुद्धोदक स्नपयां समर्पयामि शुद्धोदक स्नपयां समर्पयामि शुद्धोदक स्नपयानन्तरं हलोदक स्नपयं च करिष्ये ओम यापनिर्या अमराश्वायास्य पुष्पे बृहस्पति प्रसूतास्तानं सन्दकं रसः ओम शास्त्रतीर्षं देवं विस्साक्षं विष्णुं विश्वं नारायणं देवमक्षरं परमं पदं विशुद्धप्रमाणं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तुपजीवति पद्मस्पस्तात्मेश्वरं शाश्वतं शमोचितं नारायणं महात्मेयं विश्वात्मानं नारायणं नारायण प्रोद्योगिरात्मा नारायण प्राह नारायण ब्रह्मब्रह्मात्मकं नारायण प्राह नारायण ध्यान नारायण प्राह यज्ञ सर्वं दृश्ये श्रेयविभाग अंतर्वैद्य सर्वं व्याप्य नारायण प्राह अनंत प्रत्येकं कलियुगं सुरेन्द्रं विष्णुं भवन् पद्मकोशं प्रदेगास्त्रं अधौनिस्तस्यान्यनाध्यापकस्थिति ज्वालामालाकरं स्वस्याय ब्रह्मादं सप्तदशक्षरादित्रं भक्त्याप्ते सुशरणं संस्कृतं सर्वप्रतिष्ठितं तस्यमध्यमार्गे विश्वाक्षरिक्षणं सोक्तनाहारकर्तवे सर्वेगोष्ठोदसायस्य सुत्रां स्वदात्मस्वदेहमावाकरस्तुतां तस्यमध्यमनिष्ठानियोमोत्पादस्तां निरतोदमध्यस्तां जिल्लेके महात्मरां देवार्षुकमस्तक्रीविताभाः तस्याः ब्रह्मा आत्मा जगद्राः तद्ब्रह्मदिवसारस्तेन्द्रसोक्षरं परमात्मरान् राजाधिराजाय प्रत्यसाहिने नमो वै श्रवणाय समे कामान् कामकामयोग्यं कामेश्वरो वै श्रवणोददातु वीराय श्रवणाय महाराजाय नमः ओम तत्ब्रह्मा ओम तत्तायो ओम तदात्मा ओम तत्सत्यं तत्सर्वं तत्रोन्नतः अन्तश्चरणभूतेषु गुहायां विश्वमुद्दिषु त्वं यज्ञस्वपशत्कारं पवित्रस्तमोरं भक्तं प्रजापते त्वन्तराम आपो ज्योतिरसः अमृतमोद्भवत्रम् अधैतं चन्द्रं विष्णुं यज्ञेवान्तरप्रतिष्ठितं स्तोत्राज्योति विष्णवे स्वाहा ज्ञाये स्वाहा प्रतिष्ठाये स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वीर वेंकट सत्यनारायण महाविष्णु स्वरूप साक्षात् वीर वेंकट सत्यनारायण स्वामी देवता परिचिद्धं विधाविति हलोदक स्नपयां समर्पयामि हलोदक स्नपयानन्तरं परिशुद्धाम् आचमनं समर्पयामि यजमानस्य सकलविधां संकल्पितां धर्माभिष्टफलसिद्धिरस्तु सकलविधमनोवाञ्छा फलसिद्धिरस्तु पौत्रपौत्राभिवृद्धिरस्तु आचिन्द्रार्थं भक्षाभिवृद्धिरस्तु धनकनकवस्तुवाहनसंसिद्धिरस्तु सकल इतिबाधा निवारणासिद्धिरस्तु शरीर आरोग्यदाफलसिद्धिरस्तु वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपाकटाक्षसिद्धिरस्तु
सत्यनारायण स्वामी देवता प्रीत्यर्थम नीराजनं दर्शयामि नीराजनंतरं परिशुद्धाग्नि समर्पयामि नमस्करोमि सत्यनारायण स्वामी की जय। ओम सत्यनारायण स्वामी देवता प्रीत्यर्थम यथाशक्ति आसनेन अष्टदल पद्मं लिखित्वा तन्मध्ये सत्यनारायण स्वामी रचित बिंबेन स्थापितं कुरु इति श्री वीरवेंकट सत्यनारायण स्वामी देवता प्रीत्यर्थम प्राण प्रतिष्ठापनाख्यं कर्म करिष्ये। ओम वस्य श्री सत्यनारायण स्वामी देवता प्राण प्रतिष्ठापन महामंत्रस्य ऋग्यज सामधर्वाणि छन्दांसि प्राणशक्ति परा देवता राम बीजं ह्रीं शक्ति क्रोम कीलकं यं रं लं वं शं शं हं लं क्षं सत्यनारायण प्राणाः यः प्राणाः वाङ्मनश्चक्रुचोक्तिपाधानं सुखं चिरन्ति स्तन्तुस्साः इति श्री रचितबिम्बेऽस्मिन् कलशेऽस्मिन् यथाशक्ति चित्रपटेऽस्मिन् यथाशक्ति सत्यनारायण स्वामी देवता प्राण प्रतिष्ठापनाख्यं कर्म करिष्ये। ओम श्री स्वामी सर्वं जगन्नाथाय तावत् त्रिवीतं रचितबिम्बेऽस्मिन् कलशेऽस्मिन् चित्रपटेऽस्मिन् सन्निधं कुरु। सत्यनारायण स्वामी देवताभ्यो नमः। राम गुष्टाभ्यो नमः। ह्रीं दक्षिणेभ्यो नमः। रूं मध्यमाभ्यो नमः। ह्रीं मनाम्काभ्यो नमः। ओं कनिष्ठिकाभ्यो नमः। राः गणनमस्ताभ्यो नमः। रां प्रदियाय नमः। ह्रीं सरिसे स्वाहा। रूं शिखाय विष्णु। ह्रीं कवचाय ओं। रूं नेत्रत्रयाय विष्णु। राः हस्ताय भवस्वरोमिति दिग्बन्धाम् ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगी हृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपाकटाक्ष संयुक्तं ध्यायामि ध्यानं समर्पयामि। सत्यनारायण स्वामी देवता अपने सत्यनारायण स्वामी देवता आत्मा देवानां आसनं सत्यनारायण स्वामी देवताभ्यो नमः। नानाविधरत्नरत्नखचितसिंहासनं समर्पयामि। सत्यनारायण स्वामी देवताभ्यो नमः। पाद्यं साक्षात् पाद्यं समर्पयामि। वीरवेंकट सत्यनारायण स्वामी देवताभ्यो नमः। हस्ते अर्घ्यं समर्पयामि। वीरवेंकट सत्यनारायण स्वामी देवताभ्यो नमः। मुखे शुद्धार्घ्यं समर्पयामि। औपचारिकस्नानं ओम नमो भूताय साक्षात् चंद्रगंधां धारयामि। वक्षस्थलेन महालक्ष्मी आवाहयामि। वीरवेंकट सत्यनारायण स्वामी देवताभ्यो नमः। साक्षात् चंद्रगंधां धारयामि। कंठस्य वन्दार्थं नानाविध परिमल पुष्पां समर्पयामि। पुष्पाणि पूजयामि।
वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्धिं विधायति अधांग पूजं च करिष्ये ओम केशवाय नमः पादौ पूजयामि ओम गोविंदाय नमः गुरुको पूजयामि इंदिरापते नमः जिह्वे पूजयामि अनघाय नमः जरणी पूजयामि ओम जनार्दनाय नमः गुरु पूजयामि ओम विष्णुश्रवसे नमः कटिं पूजयामि ओम पद्मनाभाय नमः नाभिं पूजयामि ओम कुक्षस्थाकलभुवनाय नमः उदरं पूजयामि ओम लक्ष्मी वक्षस्थलाय नमः वक्षस्थलं पूजयामि ओम शङ्खचक्रगदा सारङ्गपाणिये नमः बाहुं पूजयामि ओम कम्बुकण्ठाय नमः कण्ठं पूजयामि ओम पूर्णेन्दुनिभवन्ताय नमः वक्त्रं पूजयामि ओम कुंडकमलदंताय नमः दंतान् पूजयामि ओम नासिकाग्रमौक्तिकाय नमः नासिकां पूजयामि ओम रत्नकुण्डलाय नमः कर्णौ पूजयामि ओम सूर्यचन्द्राग्निधारिणे नमः नेत्रे पूजयामि ओम सुललाटाय नमः लालाटं पूजयामि ओम सहस्रशिरसे नमः शिरं पूजयामि वीर वेंकट सत्यनारायण स्वामी देवताभ्यो नमः सर्वाणि इंद्राणि पूजां समर्पयामि वीर वेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपा कटाक्ष सिद्धिं विधायति अधांग पूजां समर्पयामि अष्टोत्तर शतनाम पूजं च करिष्ये सत्यनारायण स्वामी देवताभ्यो नमः अष्टोत्तर शतनाम पूजं च करिष्ये ओम सत्यदेवाय नमः ओम सत्यात्रे नमः ओम सत्यभूताय नमः ओम सत्यपुरुषाय नमः ओम सत्यनाथाय नमः ओम सत्यसाक्षिणे नमः ओम सत्ययोगाय नमः ओम सत्यज्ञानाय नमः ओम सत्यज्ञानप्रियाय नमः ओम सत्यरथे नमः ओम सत्यसंभवाय नमः ओम सत्यप्रभवे नमः ओम सत्येश्वराय नमः ओम सत्यकर्मणे नमः ओम सत्यपवित्राय नमः ओम सत्यमंगलाय नमः ओम सत्यकर्ताय नमः ओम सत्यप्रजापतये नमः ओम सत्यविक्रमाय नमः ओम सत्यशुद्धाय नमः ओम सत्यसिद्धाय नमः ओम सत्याच्युताय नमः ओम सत्यवीराय नमः ओम सत्यबोधाय नमः ओम सत्यधर्माय नमः ओम सत्याग्रजाय नमः ओम सत्यसंतुष्टाय नमः ओम सत्यवराहाय नमः ओम सत्यपारायणाय नमः ओम सत्यपूर्णाय नमः ओम सत्यौषधाय नमः ओम सत्यसाक्षराय नमः ओम सत्यप्रवर्तनाय नमः ओम सत्यविभवे नमः ओम सत्यदेशताय नमः ओम सत्यश्रेष्ठाय नमः ओम सत्यविक्रमणे नमः ओम सत्यधन्वने नमः ओम सत्यवेदाय नमः ओम सत्याधीशाय नमः ओम सत्यक्रतवे नमः ओम सत्यकालाय नमः ओम सत्यवत्सलाय नमः ओम सत्यवसवे नमः ओम सत्यमेघाय नमः ओम सत्यरुद्राय नमः ओम सत्यब्रह्मणे नमः ओम सत्यामृताय नमः ओम सत्यवेदांताय नमः ओम सत्यचतुरात्रे नमः ओम सत्यभौत्रे नमः ओम सत्यसुचे नमः ओम सत्याक्षिताय नमः ओम सत्येन्द्राय नमः ओम सत्यसुंदराय नमः संगराय नमः ओम सत्यस्वर्गाय नमः ओम सत्यमेधयामयाय नमः नियमाय नमः ओम सत्यमेधाय नमः ओम सत्यवेद्याय नमः ओम सत्यपीयूषाय नमः ओम सत्यमायाय नमः ओम सत्यमोहाय नमः ओम सत्यसुरानंदाय नमः ओम सत्यसागराय नमः ओम सत्यतमसे नमः ओम सत्यसिंहाय नमः ओम सत्यमृगाय नमः ओम सत्यलोकपालकाय नमः ओम सत्यस्थिताय नमः ओम सत्यदिक्पालकाय नमः ओम सत्यधनुर्धराय नमः ओम सत्याम्बुजाय नमः ओम सत्यवाक्याय नमः ओम सत्यगुरवे नमः ओम सत्यन्यायाय नमः ओम सत्यसाक्षिणे नमः ओम सत्यसंप्रदाय नमः ओम सत्यसंप्रदाय नमः ओम सत्यमहते नमः ओम सत्यवायुवे नमः ओम सत्यशिखराय नमः ओम सत्यानंदाय नमः ओम सत्यराजाधिराजाय नमः सत्याधिराजाय नमः ओम सत्यसेपालाय नमः ओम सत्यविद्याय नमः ओम सत्योदराय नमः ओम सत्यहृदयाय नमः ओम सत्यकमलाय नमः ओम सत्यनाराय नमः ओम सत्यास्ताय नमः ओम सत्यवाहवे नमः ओम सत्यमुखाय नमः ओम सत्यपाय नमः ओम सत्यदंष्टाय नमः सत्यनाशिकाय नमः ओम सत्यश्रोताय नमः ओम सत्यचक्षुषे नमः ओम सत्यशिरसे नमः ओम सत्यमुकुटाय नमः ओम सत्याम्बराय नमः ओम सत्याभरणाय नमः ओम सत्यायुधाय नमः ओम सत्यसेवावल्लभाय नमः श्रीवल्लभाय नमः ओम सत्यगुप्ताय नमः ओम सत्यपुष्कराय नमः ओम सत्यद्रुताय नमः ओम सत्यभावनताय नमः ओम सत्यगृहरूपिणे नमः ओम सत्यप्रहरणायुधाय नमः वीर वेंकट सत्यनारायण स्वामी देवताभ्यो नमः वीर वेंकट सत्यनारायण स्वामी देवताभ्यो चित्तम् अष्टोत्तर शतनाम पूजां समर्पयामि
सद्गुरु श्री साईनाथ देवता अव्याज पूर्वक करुणा कृपा कटाक्ष सिद्धं वीर वेंकट सत्यनारायण स्वामी गतेन सद्गुरु श्री साईनाथ देवता प्रीत्यर्थं साई अष्टोत्तर शतनाम पूजं च करिष्ये ओम श्री साई साईनाथाय नमः ओम लक्ष्मी नारायणाय नमः ओम कृष्णदास सोमार्च रूपाय नमः ओम शेष साई नमः ओम गोदावरी तट श्रीनिवासाय नमः ओम भक्तवायाय नमः ओम सर्वरंगियाय नमः ओम भूतावासाय नमः ओम भूतभविष्यद्भावचनाय नमः ओम कालादिताय नमः ओम कालाय नमः ओम कालकालाय नमः ओम कालतत्परफलाय नमः ओम मृत्युंजयाय नमः ओम अमर्त्याय नमः ओम मर्त्याभिरुद्राय नमः ओम जीवाधाराय नमः ओम सर्वाधाराय नमः ओम भक्तावस्मत्ताय नमः ओम भक्तवरज्ञाय नमः ओम मन्नवस्त्रदाय नमः ओम आरोग्यक्षेमदाय नमः ओम धर्मांगल्यदाय नमः ओम वृद्धिसिद्धिदाय नमः ओम पुत्रमित्रकलत्रबन्धुदाय नमः ओम योगक्षेमवहाय नमः ओम पापताण्डवाय नमः ओम मार्गबन्धवे नमः ओम भक्तमुक्तिस्वर्गापमर्गराय नमः ओम प्रियाय नमः ओम प्रियभद्राय नमः ओम मंतर्याय नमः ओम सच्चिदात्मने नमः ओम नित्यानन्दाय नमः ओम परमसुधाय नमः ओम परमेश्वराय नमः ओम परब्रह्मणे नमः ओम परमात्मने नमः ओम ज्ञानस्वरूपिणे नमः ओम जगन्नाथपितृणे नमः ओम भक्तानां मातृदापितामहाय नमः ओम भक्ताभयप्रदाय नमः ओम भक्तवत्सलाय नमः ओम भक्तानुग्रहकारकाय नमः ओम शरणागतवत्सलाय नमः ओम भक्तिसिद्धिप्रदाय नमः ओम ज्ञानवैराग्यप्रदाय नमः ओम प्रेमप्रदाय नमः ओम संशय दोदोत्पल्य पापकर्मवासनां क्षेत्राय नमः ओम हृदयग्रन्थिभेदकाय नमः ओम सर्वभक्तृणे नमः ओम शुद्धसत्त्वसिद्धाय नमः ओम गुणादिगुणात्मने नमः ओम अनन्तकल्याणाय नमः ओम जयिने नमः ओम अपराजिताय नमः ओम दुर्दर्शाक्षोभ्याय नमः ओम त्रिलोकेश्वरघातने नमः ओम वसतिरहिताय नमः ओम सर्वसिद्धमूर्ते नमः ओम स्वरूपसुन्दराय नमः ओम सुलोचनाय नमः ओम बहुरूपविश्वमूर्ते नमः ओम मरूपात्मिकाय नमः ओम मज्जाय नमः ओम सूक्ष्माय नमः ओम सर्वान्तर्यामी नमः ओम मनोभागविकाय नमः ओम प्रेममूर्ते नमः ओम सर्वदुर्लभाय नमः ओम सहाय नमः ओम मनाद्यवाद्यवे नमः ओम सर्वभारते नमः अकर्माणिकस्प्रवणे नमः ओम पुण्यश्रवणकीर्तनाय नमः ओम तीर्थाय नमः ओम वासुदेवाय नमः ओम सदांगदे नमः ओम सत्रायणाय नमः ओम लोकानाथाय नमः ओम पावनाय नमः ओम अमृतांशे नमः ओम भास्करप्रभवे नमः ओम ब्रह्मजनतमस्याय नमः ओम सत्यधर्मपरायणाय नमः ओम सिद्धेश्वराय नमः ओम सिद्धसंकल्पाय नमः ओम योगीश्वराय नमः ओम भगवते नमः ओम भक्तवत्स्याय नमः ओम सत्पुरुषाय नमः ओम पुरुषोत्तमाय नमः ओम सच्चिदानन्दबोधकाय नमः ओम कामादिशक्तये नमः अभेदप्रदाय नमः समसर्वमतसमुदाय नमः श्री दक्षिणामूर्ते नमः ओम श्री वेंकटेश्वराय नमः ओम भक्तानन्दशीलाय नमः ओम ब्रह्मनाथ नमः संसार सर्वक्षेत्राय नमः ओम सर्वविश्वतोमुखाय नमः ओम सर्वान्तसहिताय नमः ओम सर्वमंगलकराय नमः सर्वाभिष्टप्रदाय नमः समस्तनाट्यस्थापनाय नमः समर्थ सच्चिदानंद श्री साईनाथाय नमः समर्थ सच्चिदानंद सद्गुरु श्री साईनाथाय नमः समर्थ सच्चिदानंद सद्गुरु श्री साईनाथाय नमः सद्गुरु श्री साईनाथ देवताभ्यो नमः साई अष्टोत्तर शतनाम पूजां समर्पयामि वीर वेंकट सत्यनारायण स्वामी देवता योगशक्ति रूपेण साक्षात् श्री रमादेवी देवता संपूर्ण अनुग्रह कृपा कटाक्षं श्राद्धं रमादेवी देवता स्वरूपं महालक्ष्मी करुणा कृपा कटाक्ष सिद्धं महालक्ष्मी अष्टोत्तर शतनाम पूजं च करिष्ये ओम लक्ष्मीं क्षीर समुद्राज्ञां श्रीरंगधामेश्वरीं दासे भूतसमस्तेवतां लौकिक दीपांकुरां श्रीमन् मंदकटाक्षलब्ध विभव ब्रह्मेन्द्र गंगाधां वाम त्रैलोक्यकुटुंबिनीं सरस्यां वन्दे मुकुन्द प्रियं शुद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी श्यामसुन्दरं सर्वदा पुराण शोभास विहितमुद्रां तरेर्वन्तीं कमलासनस्तां बालार्ककोटिज्ञात्रेत्रां भजयामां विघ्नेश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्ते महादेव्ये च विद्महे विष्णुपत्न्ये च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम महालक्ष्मी नमः ओम प्रकृति नमः ओम कृति नमः कृति नमः भक्ति नमः वाचि नमः पद्मालयाय नमः पद्माय नमः सुखि नमः स्वाय नमः सुधाय नमः सुधाय नमः धन्ये नमः हिरण्ये नमः लक्ष्मी नमः चतुष्टय नमः वामने नमः चिरवती तिरुवती धर्मवस्त्र नमः कांताय नमः काम्याय चक्रवर्ती सुंदर प्रभु धर्मार्ग नमः बलवान शुद्ध नमः लोक शोक विनाश नमः नमः लोकमात्र नमः पद्मसुंदरे नमः पद्मोत्थाय नमः पुत्ररत्नापने नमः देवी नमः निर्वाह पद्मगंधिनी नमः पुत्रं धर्मसुंदर नमः सर्वं भगवान मजद्रुदन मचुंदार मजद् प्रसोद नमः चतुर्भुजाय नमः इंद्राय नमः रूपैर्वेदी शीघ्रं दासनाय नमः मुष्टिं शिवाय शुभति नमः विमलाय नमः विष्णुदेवी नमः सुंदर नमः शुक्लवाय नमः शिवाय नमः भास्कर नमः बेलवालियाय नमः वरदाय नमः सुंदर नमः दर्शन पारं नमः हेमाल नमः दर्शन नमः सिद्धि नमः शरण सौम्य नमः शुभ प्रदान नमः प्रवेशवर नमः लक्ष्मी नमः स्वरूप नमः शुभारंभ नमः समुद्र दिने नमः जय नमः मंगल नमः दिव्य नमः विष्णु नमः समुद्र नमः प्रसन्नाक्षी नमः नारायणी समाधि नमः नमः देवी नमः समुद्र पर नमः नवदुर्गाय नमः महाकाय नमः ब्रह्म विष्णु समाधि नमः नमः भुवनेश्वर नमः श्री महालक्ष्मी उदाभ्यं नमः श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ओम महालक्ष्मी नमः श्री विष्णु स्वरूप वक्षस्थलाय नमः महाविष्णु देवताभ्यं नमः महालक्ष्मी देवताभ्यं नमः संपूर्ण अनुग्रह कृपा कटाक्षं श्राद्धं नानाविध परिमल पत्र पुष्पम् अष्टोत्तर शतनाम पूजां समर्पयामि धूपमाग्रापयामि
వీరవేంకట సత్యనారాయణ స్వామి వ్రతేన నానావిధం పరిమళ పత్ర పుష్పస్తోత్రం శతనామ పూజానంతరం ధూపాగ్రాపయామి. ఓం వనస్పతే భవైరూపేణ నాదం ధైర్యముదాగ్రే సర్వదేవానాం ధూపోయం ప్రతికేతం ధూపమాగ్రాపయామి. ధూపమాగ్రాపంత్రం సాక్షాత్ దీపం సమర్పయామి. ధూపదీపానంతరం పరిశుద్ధాత్మ సమర్పయామి. నైవేద్యం వీరవేంకట సత్యనారాయణ స్వామి దేవత సంపూర్ణ అనుగ్రహం కృపాకటాక్ష సిద్ధం నానావిధం ఫల నైవేద్య నివేదయామి. వీరవేంకట సత్యనారాయణ స్వామి దేవత చిత్తవాహనం భోస్వాహం భర్గో దేవస్య దేవేహి ధియో యో నః ప్రచోదయాత్ సత్యం అపస్వాక్యేన ప్రతిష్ఠామి అమృతమస్తమృతమస్తమృతి రాజుద్రవరాజ్యేన సదే వరణేన శాస్త్రబలాన్వేన అదృష్టబలాన్వేన ఓం ప్రణాయ స్వాహా ఓం మపానాయ స్వాహా ఓం జ్ఞానాయ స్వాహా ఓం ఉదనాయ స్వాహా ఓం సమానాయ స్వాహా ఓం బ్రహ్మణే స్వాహా మధ్యమధ్యే పాణిక్షాళయామి ముఖే శుద్ధాన్ని సమర్పయామి ముద్రాభూషణం సమర్పయామి భోగే బలస్య కర్పూరైనామలిగలైకముక్తాత్మనాయకం తాంబూలం ప్రతికేతం తాంబూలార్థం సాక్షాత్ తాంబూలం సమర్పయామి హిరణ్యపాత్రమితి నీరాజనం వీరవేంకట సత్యనారాయణ స్వామి దేవత సంపూర్ణ అనుగ్రహం కృపా కటాక్ష వస్త్రార్థం హిరణ్యపాత్రమితి ఏకదా బ్రహ్మణోపారతి ఏకదేవ యజమానాయ స్మయోదాతి నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణుః ప్రచోదయాత్. వీరవేంకట సత్యనారాయణ స్వామి దేవతాభ్యం నమః. నీరాజనం దర్శయామి. నీరాజనంతరం ప్రశుద్ధాజం సమర్పయామి. నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణుః ప్రచోదయాత్. దివ్య సువర్ణమంత్రస్వాసార్థమక్షం సమర్పయామి. యాని కాని పాపాని జన్మాంతృతాని చాదాకర్పణ సంతే ప్రదక్షిణమణివే పాపోహం పాపకర్మాణాం పాపస్వాదరై మంత్రవేదివాం శరణాగతవత్సరాన్ దర్శనం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష. సత్యనారాయణ స్వామి దేవతాభ్యం నమః. త్రయాత్మక్ష నమస్కారాన్ సమర్పయామి. సద్గురు శ్రీ సాయినాథ దేవతాభ్యం నమః. త్రయాత్మక్ష నమస్కారాన్ సమర్పయామి. छत्रमाक्षादयामि चावरं वेजयामि चंदर्श्यामि नमस्राम्यामि सकलराजोपचार भक्तोपचार शुद्धोपचार सर्वोपचार सकलोपचार पूजां समर्पयामि. रसस्मृचाचनोमोक्त्यां तव पूजाभ्यां शून्यं संपूर्णतमादि सत्यवन्दितं चित्तमन्त्रेणं प्रियायं भक्तिनं सत्यनारायण स्वामी देवतां यत्पूजितं या देवा परिपूर्णं तस्तेन या ध्यानाभावानां सायंकाल सत्यनारायण संकल्पित साई सत्यनारायण स्वामी प्रतेन वीरवेंकट सत्यनारायण स्वामी देवता प्रीत्यर्थं निरन्तरं परब्रह्मार्पण पादार्पणमस्तु. వీరవేంకట సత్యనారాయణ స్వామి దేవతా సంపూర్ణ అనుగ్రహం కృపాకటాక్ష సిద్ధిరస్తు. యజమానశ సంకల్పితం ధర్మాభీష్టం సిద్ధిరస్తు. సంకల్పితం సకల గమనో వాంఛా ప్రసిద్ధిరస్తు. సంపూర్ణ ఆయురారోగ్యైశ్వర్యాభివృద్ధిరస్తు. వీరవేంకట సత్యనారాయణ స్వామి దేవతా ప్రతేన యథాశక్తి వ్రత కథా పారాయణాఖ్యం కర్మ కరిష్యే. వీరవేంకట సత్యనారాయణ స్వామి దేవతాభ్యం నమః. శ్రీ సచ్చిదానంద సద్గురు సాయినాథ మహారాజ్ की जय. गुरुर् ब्रह्मा गुरुर् विष्णु गुरुर्देवो महेश्वर गुरुर् साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः. सत्यनारायण स्वामी व्रत chapter 1. Once upon a time, while traveling the three worlds, the Yogiras Narada Muni reached Mrityulok. He saw the human beings suffering immensely. He visited the abode, the Lord Vishnu, who alone can relieve the mankind from sufferings. There he met the Almighty Lord Vishnu with 4 arms, having Sekka, Chakra, Gada, Padma, and wearing Tulsi Mala around in his neck. He started to pray and request, "O Lord, you are the supreme power. Nothing can touch you. Nothing, not even wind or mind can get you. Your power is limitless. You know everything. You help your devotees to overcome their sufferings and sorrows." Hearing all the pleadings of Sadhu Narada Muni,
the Almighty Supreme Lord Vishnu, knowing everything, asked Narad Muni, "O Narad, why you come to me? Why have you come to me? And what do you want from me? Tell me. I want to hear the same from you." The Yogiraj Narad Muni replied, "O Lord, I just went to Mrityulok, where I saw all kind of human beings suffering in sorrow due to their previous karma. O Lord, the Almighty, is there no way that their suffering becomes less, or is it possible that they get complete moksha, that means relief from their sufferings? If so, please let us know." The Lord at once replied, "O Narad, you have asked a very good question for all benefit of all humankind. Good question for the benefit of all humankind. To free mankind from all sufferings and to ultimately reach heaven, there is one Vrath. Today, I will tell you all about it. Anyone who does Sri Satyanarayana Swamiji Vrath or Puja in the right way will get all the pleasures on earth and will reach his goal." Yogiraj Narad Muni then asked, "O Lord, has anyone kept this fast before? This Vrata is done on which day and how exactly is it done? Please do let us know all the details." Whosoever does Bhagavan Sri Satyanarayana Ji Katha with Brahmin and with his family with full rights will be relieved of his sufferings and sorrows, will be bestowed with increase and wealth, wisdom, will be blessed with children, get overall victory, increased devotion. For this prayer, one requires a dipped banana, ghee, milk, and shori. After the prayers, all present must have the prasad, then take their meals together, then sing, praise, chant mantras of Lord Satyanarayana. By doing this, their wishes will be fulfilled. This vrata in Kayug gives boon very quickly. The chapter Satyanarayana Swamiji is one over. All Satyanarayana Swami Devata, Yurnamam, Sampurna, Grahakrupa, Kadaksham, Srat, Namratamat, Chayam, Sampurnam. Veera Venkata Satyanarayana Swami Devata, Yurnamam. धूपमाग्रापयामि साक्षात् धूपं समर्पयानन्तरं दीपं दर्शयामि धूपदीपानन्तरं परशुद्धाचमं समर्पयामि वीरवेंकट सत्यनारायण स्वामी देवताभ्युत्तमं संपूर्ण कृपाकटाक्षं स्नातु now it is little bit difficult to distribute for all five members. वीरवेंकट सत्यनारायण स्वामी देवता संपूर्ण कृपाकटाक्ष सिद्धं ओम भगवत्वाः सर्वैक्यं भगवान् योगिरं प्रदुयात् भगवत्वाः प्रश्नचेव Nivediyami, Shastrabala Nivediyami, Pranaya Swaha, Samaya Swaha, Kumbhane Swaha, Madhyamagye Valimsam, Vyasam Chalayami, Palam Charam Siddham, Ajavanam Samarpayami, Bhuge Vreshchagar Pura Inakuli Vikam Uttar, Samaikum Tampu, Rampasiyam Tampuratam, Vishpadim Samarpayami, Haridevam, Bhagavatam, Nutram, Vekaneva Yamana Ismindadi, Veeravenkata Satyanarayana Swami Devata, Vinnamam, Radhakti, Radhamat Chayanantram, Satyanarayana Swami Devata, Sampurna Bhagavakaraksam Sartham, Neerajanam Darshayami, Neerajanantram, Parashuddhacham Samarpayami, Namaskaromi, Satyanarayana Swami Ki Jai, Vidyachaya Prarabha. Here, chapter 2. The Lord said, "O Narad, now I will tell you about the first person who did this fast. In a place named Sundar Kashipur, there used to live a very innocent Brahmin. In hunger and thirst, he used to roam for his daily bread. When the loving Lord saw the Brahmin in sorrow and begging daily, he took disguise of an old Brahmin and asked him, 'Oh dear, why are you so sad? Please tell me all about your difficulties. Is there any way I could help you out?' The Brahmin told the Lord, 'I am a poor Brahmin and I roam daily for bread. Do you know if there is any way to come out of all this sorrow?' The old Brahmin, that is the Lord, said, 'Lord Satyanarayana Ji grants all the wishes of all the people. Dear Brahmin, that is why, if you pray to him and keep his fast, you will overcome all your sorrow and get moksha.' After telling him all the details of the prayer and the fast, the old Brahmin, that is the Lord, disappeared. The Brahmin could not sleep that night. He kept thinking of the fast and the prayer which the Lord has asked him to do. In the morning, he woke up
with the thought that anyhow he must do the prayer, and went out for his diksha. On that day, the Brahmin got a lot of money from which he bought all the necessary things for the prayer, called his family, and did Lord Satyanarayana prayer. By doing so, the Brahmin overcame all the sorrows and became rich. From that time onwards, he used to do the prayers every month without fail. The same Brahmin, now a rich person, used to do the prayer every month without fail with his family. Once he was doing his prayer, a woodcutter passed from there. After keeping the bundle of wood outside the Brahmin's house, he went in for some water. The thirsty woodcutter saw the Brahmin doing his prayers. He bowed down to the Brahmin and asked him, "O Brahmin, what are you doing? Please tell me all about it." The Brahmin replied, "To grant all the wishes of the human beings, this fast and prayer is useful. I have acquired all the wealth and fame by doing this prayer of Lord Satyanarayana ji." After hearing about the prayer and drinking the water, the woodcutter felt happy. He ate the prasad and left for his house. Thinking of Lord Satyanarayana ji in his mind, he said, "Whatever today I get from selling the wood, I will also do this prayer." So thinking, he kept the bundle of wood on his head and left homewards. On the day, on the way home, he went roaming in Sundar Nagar for selling the wood. On that day, he got 4 times more money than usual for the wood. Feeling happy, he went and bought all the things necessary for the prayers, that is, ripe bananas, sugar, ghee, wheat flour, etc., and proceeded homewards. On reaching his house and after cleaning it, he called his family and did the prayer with due respect. The reward of the fast was that he became rich and all the pleasures of life on this earth, and in the end of his life, he went to heaven. This chapter of Lord Satyanarayana Swamy is over. All chant and say, Sri Satyanarayana Satyanarayana. Swami Devata Bhyutma Sampurnam Bhagavad Rakshasatmamniyachaya Sampurnam Satyanarayana Swami Devata Bhyutma Dhukmatra Payami Dhukmatra Kuntram Sakshat Deepam Darshayami Dhukadipalam Brahmacham Sampayami Naivedyam Bhutva Aram ये भागवत प्रसाद स्वाहा देवदेवपरिसोत्तमसुखायामि पादौ क्षणकेषु धर्मसत्यमुद्रापूर्णं समर्पयामि ताम्बूलार्थं श्राद्धं भक्तिं प्रसमर्पयामि साक्षात् ताम्बूलं समर्पयामि एकदेव जमानाय सर्वदादि वीरवेंकटस्वामी नीराजं दर्शयामि नीराजं समर्पयामि नमस्करोमि सत्यनारायण स्वामी की जय सत्यनारायण स्वामी देवताभ्यो नमः सत्यनारायण स्वामी देवता प्रीत्यर्थम सत्यनारायण स्वामी मतेन विजयगदाध्याय प्रारंभः Chapter 3. Sadharaj Narad said, "O dear people, now let me tell you another story. There was a king named Ulkamuk. He was very wise. He would go daily to the temple and give donations to the Brahmins. His wife was a pious and beautiful lady. At the banks of Madhushala river, one day when they were doing Lord Sri Satyanarayana's prayer, a wealthy businessman was passing by from there. He anchored his boat and went up to the king and asked him, "O king, what are you doing with so much bhakti? I wish to know, please tell me all about it." The king replied, "O merchant, I am praying to the great Almighty, the boon giver Lord Satyanarayana ji for a son." The merchant, on hearing this, requested the king to tell him all about the fast and prayer as he was a childless too. The king told him the full details of the prayer and fast. After hearing all the details, he decided in his mind to keep this fast. The merchant then left homewards. On reaching home, he told his wife Leelavati all about the fast and prayer and said, "We will do this fast when we get a child." One day, with the grace of Lord Satyanarayana ji, his wife became pregnant. In 10 months' time, she gave birth to a beautiful daughter. They named her Kalavati. Days passed by. One day, Leelavati slowly and sweetly reminded her husband about the prayer and fast and requested him to fulfill his promise. The merchant told his wife that during the time of Kalavati's wedding, it would be easy to observe the same. For at the moment, he was busy in business, so saying he left for his business trip to various villages. Kalavati grew up to a beautiful girl. When the merchant saw that his daughter was of marriageable age, he
He called the matchmaker and requested him to search an equal match for his daughter. Hearing the merchant's request, the matchmaker reached Kanchan Nagar. From there, he brought the proposal of a young, handsome boy. The merchant liked the proposal, for the boy had all good qualities too. He then spoke to the boy's parents and fixed his daughter's marriage. The marriage was done with all the religious ceremonies and rituals. Unfortunately, the merchant forgot all about his promise to do Lord Satyanarayana's prayer and fast. The Lord got angry at the false promise made by the merchant. The merchant, after a few days, left for his business trip with his son-in-law. They anchored their boat in a beautiful village named Rathanpur. In those days, King Chandraketu used to rule the village. The Lord was angry with the merchant for the false promise made by him, and so he wanted to teach him a lesson. One day, the thieves robbed the wealth of the king, and they went and stayed where the merchant was staying. Seeing the gods following them, they left all the loot over there, where the merchant was staying, and hid themselves. When the gods reached the merchant's place, they saw all the king's wealth. Thinking them to be robbers, they handcuffed the merchant and his son-in-law and took them to the king and told him that they were responsible for the theft. The king, without questioning or listening to them, ordered to put them in a dark cell. Due to Lord Satyanarayana's Maya, nobody heard them. Even their wealth was confiscated by the king. At the merchant's house, the thieves robbed all their wealth, and his wife and daughter had to beg for their daily bread. One day, begging for food, Kalavati reached a Brahmin's house, where at that time Lord Satyanarayana Puja was going on. After listening to the prayer and taking the prasad, she left for home. By that time, it became dark. Leelavati was worried. She asked her daughter Kalavati, "Why are you so late?" To which Kalavati told her mother, "Oh mother, today in a Brahmin's house, I heard a prayer. By doing this prayer and fast, all your wishes get fulfilled." On hearing this, Leelavati started doing all the preparation for the prayer of Lord Satyanarayana. She did the fast and prayer and asked the Lord for forgiveness and prayed that her husband and her son-in-law should return home safely. Lord Satyanarayana was pleased with the prayer and the fast. One day he told King Chandraketu in his dream, "O king, you must release the merchant and his son-in-law from the dark cell tomorrow morning. Given them their wealth and set them free. If you do not do so, your kingdom will be destroyed." In the morning, the king called the court people and told them about the dream. The court people, after hearing about the dream, came to the conclusion to free the merchant and his son-in-law. They asked the gods to bring the prisoners from the dark cell. King Chandraketu gave them good clothes and the wealth and plus some more and set them free. The king told them that due to their wrongdoings, they had to undergo this suffering. But now there was nothing to fear and they could go back home. They bowed down to the king and left homewards. This chapter of Lord Satyanarayana is over. All chant say Sri Satyanarayana Ki Jai. वीर वेंकट सत्यनारायण स्वामी देवता छिन्न महाद्वितीय अध्याय का संपूर्णम् धर्माग्रा प्रयाग धूपो यं प्रतिदिनं धर्माग्रा पत्रस्य कुंडलस्य कुंडलिपात्र प्रविष्टाय सौख्यं नैवेद्यं भोक्त्वा सत्यनारायण स्वामी देवता छिन्न महाद्वितीय देवदेवाचार्यपालयामि माधव क्षणमते धातुसोऽयं ताम्बूलार्थवस्त्रार्थं साक्षात् ताम्बूलं समर्पयामि हिरण्यवात्रविराजं हिरण्यवात्रं रासो एकदेवजमानाय स्त्रीयो ददाति लक्ष्मीराष्ट्रस्य विदया मासकं श्रीयामसि सन्ततं श्रीरस्तु मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु समस्तसत्तु साईनाथ महाराज की जय मेरे वेंकटनाथ स्वामी देवता प्रतेन चतुर्थाध्याय भाग प्रारंभः Chapter 4. Suchi said, Merchant prayed first and then gave some wealth to the Brahmin before starting his journey homewards. When they went little further, Lord Satyanarayana wanted to test them. He took the disguise of an old man and went up to the merchant and asked him, "What is this in your boat? Give me a little from there." In his ego and pride, Merchant replied, "Oh, old man, we have nothing in our boat except hay and leaves." On hearing such harsh words of the merchant, Lord said, "Your words will be true." So saying,
He went from there and sat on the bank of the river. When the Lord went away, the boat started to rise higher in the water. The merchant was surprised at this. When he went to check in the boat, he saw that his boat was filled with leaves and hay only. Seeing this, he fainted. When he came to his senses, he was very much worried. He said, "How could this happen?" At this time, his son in law told him, "Do not cry over this. All has happened because you spoke harshly to the old man and you lied to him. Still, nothing is lost. You could go back to him and ask him for forgiveness, and he will set everything right." The merchant, after hearing the words of his son in law, went in search of the old man. He bowed down before him and with respect said, "O Lord, please forgive me for the false, harsh words that I have spoken to you." So saying, he bowed down with tears of sorrow in his eyes. When the Lord saw the merchant in this state of sorrowfulness and crying for forgiveness, he said, "Do not cry. Listen to me, O foolish person. Due to your false promise, you have seen all this sorrow and suffering." On hearing the Lord say this, merchant said, "O Lord, nobody can recognize your Maya. Not even gods or the Brahmins know your ways or form. I promise that I will pray to you." So saying, he asked for forgiveness. He said, "Please forgive me and let my boat be filled with wealth once again like before." On hearing the merchant's word filled with bhakti, Lord was happy and he fulfilled his wish. When merchant mounted his boat and saw it full with wealth again, he thanked the Lord and said, "With Lord Satyanarayana's grace, my wish is fulfilled. When I reach home, I will do his prayer and fast." So saying, he left homewards. When the merchant saw that his hometown Rathanpur is nearing, he sent a messenger in advance to his house to inform his wife and daughter of his homecoming. The messenger, on reaching the merchant's house, bowed down to the merchant's wife and gave them the most awaited news that the merchant and his son in law have reached Rathanpur. Leelavati had just finished doing her Satyanarayana puja. She told her daughter to finish doing the puja and then come and receive her husband and her father. Kalavati finished doing her quickly and without taking the prasad left to meet her husband. The Lord got angry at her behavior, so he drowned her husband in with the boat. When Kalavati did not see her husband, she was shocked and she fainted on the floor. On seeing his daughter in this state of affair and the state of disappearance of the boat, the merchant was shocked. He prayed to Lord Satyanarayan, asked him for forgiveness, and prayed to Lord to take him out of this difficulty. The Lord then made an announcement: "O merchant, your daughter is in a hurry to meet her husband has left my prasada. Hence you can't see her husband. Now, when she goes back and takes the prasad with due respect and then returns, only then she will see her husband." On hearing the voice, Kalavati ran home, ate the prasada, and came back and met her husband. When husband saw this, he was very happy. The merchant then did Lord Satyanarayanji's prayer and fast with his family every month. Finally, he had all the pleasures of the life, and after death, he went to heaven. This chapter of Lord Satyanarayanji is over. All chant Lord Satyanarayanji ki jai. मेरे वेंकट सत्यनारायण स्वामी देवताभ्यो नमः। चतुर्थ्याध्याय प्रारंभं सम्पूर्णं धर्माग्राह्याय वस्पत्येव वैकुण्ठैः कोऽयं प्रतिविदं धर्माग्राभ्यन्तरं दीपं दर्शयामि। भवदीपानन्तरं परशुद्धां समर्पयामि। तत्सर्वैकं भूत्वा देवतर्मये
मध्यमध्यपायसोऽप्यमस्त्रक्षालयामि पादमुक्षाणं केशुद्धम् आदिमुत्सोऽप्ययामि ताम्बूलार्थं श्राद्धं सर्वसर्पं साक्षात् ताम्बूलं समर्पयामि एकदैवजमानायस्तयोगादि वीरविक्रदत्तरणस्वामियुता सम्पूर्णः ग्रहकृपाणाक्षं श्राद्धं निराजनं दर्शयामि नमस्करोमि सत्यनारायण स्वामी की जय पंचमाध्याय कथाप्रारम्भः Sutji said, "O people, listen further to another story. A king named Tungadwas was famous for his generosity to his subjects, but he had to suffer a lot due to the disrespect he had shown to the prayer of Lord Satyanarayana and his prasad, which he did not accept when it was offered to him. One day, when hunting in a forest, he sat down under a tree. There he saw a few villagers doing the prayer of Lord Satyanarayana. The king saw all his, but due to his false ego, neither did he join them nor bow down to the idol of the Lord. When the villagers gave him the prasad, he did not accept it and went away from there. When the king reached his kingdom, he saw that everything was destroyed and all his 100 sons were lying dead on the floor. The king realized that this had happened all due to his false ego. So, thinking, he started walking towards the place where the villagers were doing their prayers. There, with them, he did the prayers of Lord Satyanarayana and had the prasad and charna amrit, that is, milk, sugar, curds, tulsi leaves, and honey mixed together, and put it in all his sons' mouth. By doing this, all his sons became all right. He got back all his wealth and comforts of life, and finally, in the end, after he died, he went to heaven. Anybody who keeps this fast with full faith and recite the prayers of Lord Satyanarayana, all his wishes will be fulfilled. With the grace of the Lord, he will get eternity. The wealthless will receive wealth and will go to heaven, and finally will come out of the circle of birth and death. The names of the persons who kept this fast and took rebirth are as follows. The Brahmin took birth as Sudama, and in his entire life he served the Lord Krishna and attained moksha. King Ulkamuk took birth as King Dashrath, and in that life he became the father of Lord Rama and attained eternity. The merchant took birth as King Morath, who cut his son in half and offered to the Lord and got moksha. King Tungadwas took birth as Kevat, who took Lord Rama across the river, served him, and got moksha. In this way, whoever does the Lord Satyanarayana Swami prayer will be free from all sorrows and will ultimately reach heaven and get moksha. This chapter of Lord Satyanarayana is over. All chant or say Lord Satyanarayana Swami Ji ki jai. जय वेंकट सत्यनारायण स्वामी देवताभ्यो नमः पंचमाध्याय कथा संपूर्णम् धर्माग्राप्य धूपोऽयं प्रतीकं धर्माग्रामन्त्रं दीपं दर्शयामि धूपदीपानन्तरं प्रशुद्धां समर्पयामि नैवेद्यम् मुगे वृश्चिक पूरे नागवल्ली दरिद्रं ताल्कुमायं तांबूलं प्रदीपं तांबूलार्थं पुष्पाणि समर्पयामि हिरण्यपात्रं ओल्लं दयावरं योगनेते रासं भरपाति एकदैवजमानायस्तयोगादि वीरवेंकट सत्यनारायण स्वामी देवता संपूर्ण कृपाकटाक्षं सदां विराजं दर्शयामि नमस्करोमि सत्यनारायण स्वामी की जय मम पाद समस्त क्षेत्र श्री परमेश्वर उद्देश्य मेरे वेंकट सत्यनारायण स्वामी देवता सदा मंडप आवाहित देवता सकल देवता संपूर्ण अनुग्रह कृपा कटाक्ष प्रसाद धर्मजवानस्य श्रीमान श्री गोत्रोद्भवस्य शिवगोत्रोद्भवस्य पूर्ण नक्षत्र यदस्य
शिवगौरी नामनीं शिवगोत्रोद्भवस्य पौर्णनक्षत्रस्य यजमानस्य अजय कृष्णवदेशं शरीर आरोग्यदामसिद्धं यजमानस्य शिवगोत्रोद्भवस्य त्रिवादनक्षत्रस्य सुरेन्द्रनामदेशं संपूर्ण आयुरारोग्यश्वर्यावसिद्धं शिवगोत्रोद्भवस्य श्रीनक्षत्रस्य सुमित्रनामं शरीर आरोग्यदामसिद्धं समस्तमानसकलसार्थं शिवगोत्रोद्भवस्य होराटादि नक्षत्रस्य श्रीरंगनाथनामदेशं संपूर्ण आयुरारोग्यश्वर्यावसिद्धं यजमानस्य धर्मकवस्तुवाहन समिद्धं धनधान्य प्राप्त सिद्धं चंद्र साकार विनामदेशं अखंड व्यापार द्वारा धर्मकवस्तुवाहन समिद्धं शरीर आरोग्यदाम सिद्धं समस्तमान प्रत्यक्षं साधन वीर वेंकट सत्यनारायण स्वामी देवता व्रत पूजा संपूर्णता फलसिद्धिं विधायति पुनः पूजां च करिष्ये शांताकारं भुजगशयनं पद्मनाभं श्रेषं विश्वाकारं भगवद्गुरुं वेगवन्तं सुभागं लक्ष्मीकान्तं कवलनेनं योगिरित्यागम्यं वन्दे विष्णुं भवभयहरं सर्वभवोपैकनाथं महाविष्णुदेवताभ्यो नमः ध्यायामि धनं समर्पयामि आसनं समर्पयामि महाविष्णुदेवताभ्यो नमः वीर वेंकट सत्यनारायण देवताभ्यो नमः देवताभ्यो समर्पयामि हस्तेर्घ्यं समर्पयामि केशुद्धाजं समर्पयामि औपचारिक वस्त्रार्थं गन्धावस्त्रार्थं अक्षतान् समर्पयामि गन्धस्वत्रार्थं साक्षात् चतुर्गन्धान् धारयामि पुष्पाणस्त्रार्थं पुष्पाणि पूजयामि वीरवेंकट सत्यनारायण स्वामी देवताभ्यो नमः नानाविध परिमलं पुष्पान् समर्पयामि आग्रे समदेवानं धूपमाग्रां साक्षात् दीपं दर्शयामि धूपदीपानन्तरं परिशुद्धाग्निं समर्पयामि नैवेद्यवसनार्थं वीरवेंकट सत्यनारायण स्वामी देवताभ्यो नमः साक्षात् अक्षतं समर्पयामि साक्षात् ताम्बूलं समर्पयामि नीराजनं वीरवेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रहं कृपाकटाक्ष सिद्धिं साक्षात् आज्य नीराजनं दर्शयामि ओम नरियं प्रजापति गोपाय अमृतस्वाय देवते जातं सत्यनारायण स्वामी की जय राजाधिराजाय सत्यसायिने नमो वैश्वराय नमः समय कामात् कामकामाय किं कामेश्वरो वै ईश्वरो ददातु कुबेराय वैश्वराय महाराजाय नमः ओम तन्नमः ओम तत्ताय ओम तरात्मं सत्यं सर्वं तत्र नमः अंतश्चरभूतेषु भायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वशुद्धारस्त्वमिन्द्रस्त्वगोरस्त्वं ब्रह्मत्वं प्रजापतिः त्वन्दरा आपो ज्योतिरसामृतब्रह्मोत्सवम् अधैतं चन्द्रनित्यमय विष्णुः ज्ञेयमानप्रस्तुति स्तोत्रा ज्योति विष्णवे स्वाहा यज्ञाय स्वाहा कृष्णाय स्वैति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् योगी राजाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तः प्रचोदयात् महादेव्यै च विद्महे दत्तपत्न्यै च धीमहि तन्नो अनघाः प्रचोदयात् श्रीनिवासाय विद्महे सच्चिदानन्दाय धीमहि तन्नो साईनाथ प्रचोदयात् दिव्य सुवर्ण पुष्पान्तरं यानिकानि च पापानि च महान्ततानि च तानि तर्पण सन्ति प्रदक्षिणपदे पापोऽहं पापकर्माणां पापत्वास्मभाव राहिमां कृपयादेव शरणागतवत्सलम् अन्यथा शरणं नास्ति मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर देवता सहितं वीरवेंकट सत्यनारायण स्वामी देवता प्रीत्यर्थं प्रियात्मक नमस्कारान् समर्पयामि तत्रमाच्छादयामि वीरवेंकट सत्यनारायण स्वामी देवता संपूर्ण भगवान् शापं विजयामि शन्नो मित्रशंवरणः शन्नो भवत्पर्यमा शन्नेन्द्रो बृहस्पतिः शन्नो विष्णुक्रमो ब्रह्मणे नमस्ते वायु त्वमेवं प्रत्यक्षं ब्रह्मासि त्वमेवं प्रत्यक्षं ब्रह्म वदिष्यामि त्वं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु प्रवक्तारं भवतमां प्रवक्तारम् ओम शान्ति शान्ति शान्तिः यजमानस्य सह कुटुम्बस्य सवान्दकस्य सकल सर्व अरिष्ट परिहार सिद्धिद्वारा संपूर्ण आयुरारोग्य ऐश्वर्यादिसिद्धं धनकनकवस्तुवाहनं समृद्धं चन्द्रचामरादनन्तरं वृक्षं दर्शयामि गुणं सायामि आन्दोलनारोहयामि अस्मानरोहयामि गजानरोहयामि सकलाचोच्चर भक्तोच्चर सर्वोच्चरं सकलोपचार पूजां समर्पयामि यस्मिच्छाचनमप्यान्तः पूजाक्रियासु एवं संपूर्ण दैवादि सत्यवतितवचनं मंत्रीहीनं प्रियाहीनं भक्तिहीनं सत्यनारायण स्वामी देवता यत्पूजितं मया देवा परिपूर्णं तस्ते अनया ध्यान आवाहनादि
वीरस्य वीरवेंकट सत्यनारायण स्वामी देवता व्रतेन षोडशोपचार पूजाख्यं कर्मणि फलम सद्गुरु साईनाथ देवता सहित वीरवेंकट सत्यनारायण स्वामी देवता पादार्पणमस्तु। साक्षात् वीरवेंकट सत्यनारायण स्वामी देवता क्षिण्णवान् साष्टांग नमस्कारान् समर्पयामि। चित्तसागरपर्यन्तं गोब्राह्मणेभ्यो शरणं भवतु। अभिवादये वीरवेंकट सत्यनारायण स्वामी देवता संपूर्ण अनुग्रह कृपाकटाक्ष सिद्धिरस्तु। यजमानस्य सहकुटुम्बस्य क्षेमस्थैर्यविजयारोग्यैश्वर्याभिवृद्धिरस्तु तथास्तु। सकलविधमनोवाञ्छा प्रसिद्धिरस्तु तथास्तु। सकल धर्माभीष्ट फलसिद्धिरस्तु तथास्तु। एतत् साई मन्त्रधर्म प्रवर्तमान सिद्धिरस्तु तथास्तु। आदौ भूमण्डलस्थाने सकलखण्डे सकलदेशे सकलप्रजे सकल अराष्ट्र परिहार सिद्धि द्वारा संपूर्ण आयुरारोग्यैश्वर्याभिवृद्धिरस्तु तथास्तु। लोका समस्ता सुखिनो भवन्तु तथास्तु। सत्यनारायण स्वामी की जय। Sairam all, thank you all for joining on today's Paurnami Satyanarayana Swami Vratham. So we'll be doing on every Paurnami. So please join us. And I think in the next month is Guru Purnima. We'll be having a special celebration. So we'll be sending out the details, but I don't think we'll be doing Satyanarayana Swami Vratham on the Purnima day because of the Guru Purnima event. But the following month we'll be doing it. Sairam, thank you all. Thank you very much for participating. Thank you very much. श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। Yes, sponsors, please keep in mind whenever you get darshan with the Baba temple, please get the prasad and Satyanarayana Swami prasad also. Thank you. Sai Ram. Jai Sai Ram.